नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। अज्ञानांशप्रधानैः स्थिरचरनिकरव्यापिभिर्व्याप्य लोकान् भुक्त्वा भोगान् स्थविष्ठान् पुनरपि धिषणोद्भासितान् कामजन्यान् नीत्वा सर्वान् विशेषान् स्वपिति मधुरभुङ् मायया भोजयन्नः मायासङ्ख्यातुरीयं परममृतमजं ब्रह्म यत्तन्नतोऽस्मि यो विश्वात्मा विविधविषयान् वाश्यभोगान् स्थविष्ठान् पश्चाच्चान्यान् स्वमतिविभवान् ज्योतिषा स्वेरसूक्ष्मान् सर्वानेतान् पुनरपि शनैः स्वात्मनि स्थापयित्वा हित्वा सर्वान् विशेषान् विगतगुणगणः पात्रसोधस्त्रीयः चेह्य भवति। अस्तु। ओं नमो ब्रह्मादिभ्यो ब्रह्मविद्या संप्रदायकर्तृभ्यो वंशऋषिभ्यो नमो महद्भ्यो नमो गुरुभ्यः श्री श्रीरामकृष्ण परमहंसवर्येभ्यो नमः श्री श्री सच्चिद्विवेकानन्देन्द्र सद्गुरुभ्यो नमः श्री श्री सच्चिदानन्देन्द्र सरस्वती सद्गुरुभ्यो नमः। इदानीं मायया भिद्यते ह्येतत् नान्यथा करिष्यदेशः समीचीनमस्ति। कदाचित् उच्चैः भवति कदाचित् अत्यन्तं नीचे भवति। अस्तु। मायया भिद्यते ह्येतन्नान्यथा कथञ्चन समीचीनमस्ति। तत्त्वतो भिद्यमानैः मर्त्यताम् अमृतं व्रजेत्। एवमेव अस्तु। किमपि मा पर्याप्तं। पूर्वत्र द्वैतम् अद्वैतभेदः इति उक्तेपि अद्वैतभेदः नाम अद्वैतस्य कार्यं कार्यं नाम अद्वैते कल्पितमित्यर्थः। अस्माकं शब्दे भेदः नाम अन्यदन्यदिति भाति। द्वैतमपि अद्वैतमपि परमार्थसत्। केचन वदन्ति यथा अद्वैतं सत्यं द्वैतप्रपञ्चोपि सत्यः। यदि बहुत्व वोट् अस्ति चेत् तद् द्वैतस्यैव सत्यत्वं भवति। केचनैव अद्वैतिनः। अतः द्वैते सत्यत्वबुद्धिरस्तु किमर्थम् एवम् उच्यते अद्वैतवत् परमार्थसत् इति स्यात् इति कस्यचित् आशङ्का इत्यतः आह। इदानीं वस्तुनिर्णयविवेकः एकः लोकबुद्धिम् अनुसृत्य तदनूद्य अध्यारोप्य तदर्थमुपदेशः अन्यः क्रमः। अत्र मायया भिद्यते इति पदद्वयमस्ति। मायया इति पदं तु मिथ्यावभासः इत्यर्थः। चैतन्ये नामरूपात्मकं यः अवभासः सा माया। माया एव अव्याकृतं माया प्रकृतिः आकाशः इत्यादि श्रुतिस्मृत्यो अभिलप्यते। अतः मायया भिद्यते। अहं पूर्वमेव उक्तवान् भिद्यते इति क्रियापदं। भिद्यते नाम भेदं दृश्यते इत्यर्थः। मायया मिथ्यावभासेन भेदो दृश्यते। भेदो दृश्यते इत्यनुवादः माययैव इति अवधारणम्। वेदान्तेषु क्रियापदानां तात्पर्यं नास्ति इति पूर्वत्र उक्तं। पुनः पुनः अहं स्मारयामि। माययैव भिद्यते वस्तुतो भेदो नास्ति। तत्र मायायाः चैतन्यस्य स्वभावो वा अध्यासिनः नाम जीवस्य मिथ्याज्ञानेन इन्द्रियप्रज्ञया दृष्टस्य स्वभावो वा इति विवेक्तुं न शक्यते। यावत्पर्यन्तम् अध्यासः जीवस्य वर्तते तावत्पर्यन्तं देहेन्द्रियादिषु अहंता भवति,
तद्वारेणैव पश्यति तदा चैतन्यम् एवमेव दृश्यते। एवं चिन्त्यता जीवस्य ज्ञानम् अभवत् अहं ब्रह्मास्मि, तदानीं ततः परं स इन्द्रियद्वारा दृश्यते। किं ब्रह्म एवं दृश्यते वा ब्रह्मैव दृश्यते वा इति पृच्छ्यते। दृश्याभासस्तु एवमेव भवति, किन्तु बुद्धौ तावत् निश्चयः भवति इदं सर्वं ब्रह्मैव इति। दन्तिनी दारुविकारे सोऽपि दारु भवति सोऽपि तत्रैव इति एकं वाक्यमस्ति। दारुनिर्मिताः दन्ति, यदि दन्तिनं पश्यति दारु तिरो भवति, यदि दारु पश्यति दन्ती तिरो भवति। कदाचित् दन्ती दार्वेव अन्यत् किमपि नास्ति निश्चयो भवति, स उभयमपि पश्यति। आभासरूपेण दन्तिनमपि पश्यति, दारुपि पश्यति। एवं नामरूपात्मकं जगदपि पश्यति, ब्रह्म इत्यपि पश्यति। अदेव सूत्रभाष्ये एकं वाक्यमस्ति, एकस्य स्वानुभवे देहधारणज्ञानमपि अस्ति ब्रह्मात्मज्ञानमपि अस्ति इति निश्चिते भवतः कथम् आक्षेपः क्रियते? ज्ञानिनः अहं देहं धृतवान् इत्यपि अनुभवः लौकिक्या दृष्ट्या, अहं ब्रह्मास्मि इत्यपि अनुभवः, उभयमपि वर्तते। एष आक्षिपति कथं ब्रह्मज्ञानी पश्यति, तस्य अनुभवः सः। अत्र अयम् अभिप्रायः, अस्मिन् प्रपञ्चे प्रपञ्चदर्शी यः अस्ति स एक एव, इतरे दृश्याः। अतः यथा मम दृश्यते तथा तस्य दृश्यते इति तु लोकव्यवहारे। सर्वे वयं मिलित्वा एकं प्रपञ्चं पश्यामः इति अस्माकं भावना, तद्भावना कल्पना मात्रं। सर्वे एकं प्रपञ्चं न पश्यन्ति, तस्य प्रपञ्चः अन्य एव। स यथा यथा पश्यति तथैव। अहम् एकवारं पृष्टवान्, इदं वस्त्रं किं वर्णं, लोहितवर्णं वा काषायवस्त्रं किञ्चित् वर्णं दृश्यते। यथा काषायवर्णं मम चक्षुषा अनुभूयते भवतोपि तथैव अनुभूयते इत्यत्र किं प्रमाणमस्ति इति प्रश्नः। ज्ञायते वा प्रश्नः? इदानीं काषायवर्णशब्दस्तु उच्यते, काषायवर्णशब्देन मम चक्षुषा यथा अनुभवो भवति तस्यापि तथोऽनुभवो भवति इति वक्तुं उभे चक्षुषी विद्यते किल, तयोरेकः अन्यात् दृष्टः स्यात्। यथा अनेन गवाक्षेण दृष्ट्वा पुनः अन्येन गवाक्षेण एकः पश्यति, उभयथापि उभाभ्यां गवाक्षाभ्याम् एकमेव रूपमिति ज्ञायते, तथा एकद्रष्टा नास्ति। अतः व्यवहारे तावत् यथा मम दृश्यते तथा दृश्यते इति अङ्गीकारमात्रं, तथा दृश्यते इत्यनुभवो नास्ति। अन्येषाम् अनुभवस्तु अस्माकं कल्पनामात्रमिति निश्चीयता। व्यवहारे अङ्गीकुर्मः, गुडः मधुरः मम अनुभवः, किन्तु सार्वत्रिकोऽयम् अनुभवः इत्येव वदामः। यथा यथा मम अनुभवे गुडः अन्यस्यापि तथैव इति अङ्गीकारेण दोषो नास्ति। किन्तु अयं सार्वत्रिकोऽनुभवः नाम सार्वत्रिकानुभवः इति एकस्य अनुभवो वर्तते इत्यर्थः न। यत् परमार्थसत् अद्वैतं मायया भिद्यते हि एतद् तैमरिकचन्द्र अनेकचन्द्रवत् रज्जुः सर्पधारादिभेदैरिव न परमार्थतः इति उक्तम्। अतः मायया भिद्यते इत्युक्ते यो भेददृष्टिः स केवलम् आभासमात्रं परमार्थदृष्टिर्न इति न परमार्थतः। कुतः इति हेतुं वदति, निरवयवत्वाद् आत्मनः। चैतन्यं निरवयवम्, अवयवाः न सन्ति। अवयवाः न सन्ति चेत् तत्र वर्णः न भवति, तथापि आकाशे वर्णः दृश्यते। अस्माकं कल्पनायाः नियमः न भवति भो। कल्पना द्विविधा इति मया प्रथमदिने उक्तम्। एकस्तु वस्तुस्वभावेन, अन्या कल्पना अस्माकं बुद्धितन्त्रेण। बुद्धिः यथेच्छं कल्पयति, तत्तु तस्य मनसा कल्पना मात्रम्। अत एव गौडपादैरुक्तं, मनसि कल्पना यादृशी बहिः यद् दृश्यते चैतन्यं नाम सापि कल्पना, किन्तु स्वप्ने तावत् उभयमपि मिथ्या। स्वप्ने बाह्यं दृष्टं वस्तु मिथ्या, अन्तःकल्पनारूपं तदपि मिथ्या, जागृते कुतः नास्ति इति उच्यते। यथा स्वप्ने बाह्यं वस्तु कल्पनामात्रमिति उच्यते, तत्र कश्चन पुरुषः अन्तस्थं किमपि कल्पयति, अहमेवं करिष्यामि, अग्रे पठित्वा उद्योगं प्राप्स्यामि, धनं लभे, अनन्तरं काञ्चित्
परिणय इत्यादिकं कल्पनां करिष्यति किल सापि कल्पना तस्यैव कल्पना एषा कल्पना यथा स्वप्ने मिथ्या जागृति मिथ्या इति वयम् अङ्गीकुर्मः बाह्यदृष्टस्य तु जागृति सत्यता कुतः एवं भेदः इति पृच्छति उत्तरं नास्ति अस्माकं तस्य प्रश्नः समीचीनः सावयवं हि अवयव अन्यथात्वेन भिद्यते सावयवं वस्तु अवयव परिणम यथा क्षीरं दधि भवति अथवा बीजं वृक्षभावेन परिणम्यते भिद्यते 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 अनन्तरं शाखाः भवन्ति रामानुजाः वदन्ति यथा वृक्षः एकः एकत्वं सत्यम् एवं शाखा पर्णादि उपशाखादिभिः नानात्वमपि सत्यम् एवं ब्रह्म अपि सत्यं नानात्वमपि सत्यम् उभयमपि सत्यमिति ते शारीरभावेन प्रतिपादयन्ति दृष्टान्तमात्रम् अनुभवः नास्ति तथा सावयवं हि अवयव अन्यथात्वेन भिद्यते यथा मृत् घटादिभेदैः मृत् सावयवं नाम कणकणाः सन्ति तद् भिद्यते भेदभेदो भवति तस्मात् निरवयवम् अजं न अन्यथा कथञ्चन यत्र अवयवम् आकाशस्य यथा अवयवो नास्ति एवं चैतन्यस्य अवयवाः न सन्ति तत् किं वदामि इदानीं शक्तेः अवयवाः सन्ति वा न वा एनर्जि इति वदन्ति किल तत्र पार्टिकल्स् अस्ति इति अभ्युपगम्यते नास्ति इति वा न सन्ति तर्हि कथं तद् म्याटर् भवति म्याटर् अवयवाः सन्ति किल कथं भवति बहु निरवयवस्य परिणामः अनुभवविरुद्धं तद् आकाशः किञ्चित् कालं स्थित्वा किञ्चित् परिणमते वा दृष्टान्तः उच्यताम् मतम् अस्तु नाम मम प्रश्नः कथं निरवयवं वस्तु परिणमते इति लोके दृष्टान्तः कोऽपि नास्ति यदि एनर्जी निरवयवं तर्हि नैव परिणमते परिणमत इव मायया तथा वक्तुं शक्यते परिणमते द्रव्यरूपेण म्याटर् रूपेण तदेव परिणमते इत्युच्यते सः वादः असाधुः नैव परिणमते एनर्जी रूपेणैव वर्तते अस्माभिः कल्प्यते म्याटर् रूपेण उच्येत तर्हि अस्माकं पक्ष एव परिणमते इति किल रूपान्तरं भवति अगर होता तो उसको मास कहते हैं तर्हि मम प्रश्नः अगर हो जाता प्रश्नान्तरम् अन्यत् प्रश्नान्तरं म्याटर् मास् अस्ति तत्र अवयवाः सन्ति एनर्जी तत्र अवयवाः न सन्ति तर्हि तेन एतत् भवति वा तस्य परिणामः उपादानरूपेण भवति वा अदेव प्रश्नः कथं सम्भवति इति ज्ञातं वा प्रश्नः सम्भवति निरवयवं वस्तु परिणमते इत्युक्ते आकाशं कुत्रापि निधाय श्वः एतद् मञ्जुखण्डः भवति वा जलं चेत् मञ्जुखण्डः एतदस्ति किल उदाहरणतः सूर्यस्य प्रकाशः तापः दोनों पृथ्वी में आ जाते सो ताप बीच में जो स्पेस है उसमें जो कुछ मैटर नहीं है तर्हि तत् न विक्रियते सो मैटर द्वारा ये ताप यहाँ पहुँच जाते तत्रापि प्रश्नः अस्ति सूर्यस्य प्रकाशः एवं प्रवहति तत्र मैटर नास्ति क्रिया अस्ति मैटर नास्ति एवम् अयमर्थः व्यक्तिः नास्ति किमपि गच्छति द्रव्यं नास्ति गच्छति इत्युच्यते कथं इदन्तु न शक्तिरिति पार्टिकल् अस्ति वा न वो अस्माकं Space is vacuum, no material, zero material. अत्र इदानीम् आतपे कणाः सन्ति वा न सन्ति वा? आतपे कणाः न सन्ति। तर्हि एनर्जि मात्रम्। तर्हि आतपेन किमपि नोद्भवति। किमपि न नश्यति। तर्हि एतद् भवति उष्णेन एवं भवति इति उच्यते। एतद् उष्णं यदि
अगर ये उष्ण को ये पकड़ लेता तब इसका ट्रांसफॉर्मेशन हो जाता। तर्हि एतत् उष्णात् भिन्नं वा? एनर्जेः भिन्नं मैटर उष्णं रख सकता, तत्तु तदङ्गीकुर्मः, कर सकता कुछ समय, तदङ्गीकुर्मः। उष्णं धारयति, अस्तु, किन्तु उष्णात् भिन्नः वा पदार्थः? उष्णात् भिन्नः। तर्हि मैटर अन्यः, एनर्जी अन्यः, इति द्वयं भिन्नं। द्वयं भिन्नम् अवश्यं। तर्हि कथं कन्वर्षन् भवति? अगर ये एनर्जी पकड़ लेता है उस समय क्या होता है, मैटर का कुछ अलग स्टेट हो जाता है। यावत् पकड़ते हैं तावत् त्यजति, तत् समीचीनं। यावत् गृह्णाति तावत् त्यजति, किन्तु मैटर भिन्नमिति। तर्हि द्वयं वस्तु, एनर्जी एकमात्रमिति न। प्रपञ्चे एनर्जी वर्तते, मैटर अपि विद्यते, भिन्नं भिन्नमिति वक्तव्यं। तर्हि कथं मैटर एनर्जी रूपेण परिणमते इति कथम् उच्यते भवद्भिः? तत्तु न भवति। एनर्जी एनर्जी एव भवति, मैटर मैटर एव भवति। कथं परिणमते? इदानीं क्लेशः जातः। पृथक्त्वं चेत् तयोः एकम् अन्यद् रूपं भजते, तदेतद् रूपं भजते इति न शक्यते वक्तुम्। मम प्रकाशविषये इतोपि क्लेशः अस्ति। प्रकाशः चक्षुग्राह्यो वा न वा इति संशयः। तेजः तेजोद्रव्यं चक्षुग्राह्यं वा न वा? मध्ये वर्तमानं न, अत्र पतितं चेत् चक्षुग्राह्यं, मध्ये न। इदानीं प्रकाशः चक्षुग्राह्यः इति एकतो निर्णयः। मध्ये आकाशे विद्यते चेत् नैव गृह्यते इति अपरो निर्णयः। अत्र प्रकाश एव गृह्यते न पदार्थः इति एकः पक्षः। नाना पदार्थ एव गृह्यते, प्रकाशस्तु साधनमात्रमिति अपरः पक्षः। कथं पृथक्त्वं न शक्यते, यतः रूपं कस्य इति निश्चेतुम् अस्माकं साधनं नास्ति। प्रकाशं विना रूपं न ज्ञायते, पदार्थं विना प्रकाशो न ज्ञायते। रूप प्रकाशयोः पृथक्करणं नैव शक्यते। अतः तद्भिन्नं वस्तु वा एकं वा इति कथं निश्चेतव्यम्? एवम् अस्मिन् प्रपञ्चे बहुधा विकल्पः वर्तते। अत्र चैतन्यम् इति उच्यते, कान्शियस्नेस् इति। प्रकाशः रूपः, एतयोः मध्ये ये सम्बन्धः, शब्दः अर्थः। रूपं प्रकाशस्य वा अन्यस्य वा? इदं कथयतु। प्रकाशेन रूपम् अनुभवितुं योग्यं। न, प्रकाशस्यैव रूपं वा प्रकाशात् भिन्नस्य पदार्थस्य रूपं वा इति प्रश्नः। भिन्नं वा? अनुभवं, if you see that, I can see light only when there is a color. So color is rupa. So rupa, if I don't see, then there is no light for me. न तथा न। इदानीं विब्गया इति वदन्ति। विब्गया कस्य ते सप्तवर्णाः? प्रकाशस्य किल? तर्हि यत्रापि स एतस्यैव वर्णाः। सप्तवर्णाः वाटर ड्रॉपलेट्स আছে। अस्तु, उपाधिर्भवतु, वर्णः कस्य? पदार्थस्य वा प्रकाशस्य वा? न तु वस्तुनः। तर्हि लोके यद् वदन्ति सा मिथ्या। वस्त्रं अत्र पदार्थस्य वर्णः न, कस्य वर्णः? समीचीनं। तत्र एकं त्यजति, इतराणि तां प्रक्रियाम् अहं जानामि। प्रकाशे सप्तवर्णाः सन्ति, यद् दृश्यते तदेकं वमनं न बहिः रिफ्लेक्ट् करोति, इतराणि आकर्षति, अन्तः गिलति, अतः एकः वर्णः दृश्यते। एषा प्रक्रिया वर्तते। किन्तु मम प्रश्नः, सप्तवर्णाः एकस्मिन् विद्यन्ते वा? सप्तवर्णाः मिलित्वा एकः श्वेतवर्णो भवति वा? श्वेतवर्णस्यैव विभागः सप्तवर्णाः इति वा, अथवा सप्तवर्णानां राशिः श्वेतवर्णः इति एवं वदामः वा? प्रकाशः श्वेतवर्णो वा न इति पुनः विकल्पः वर्तते। प्रकाशस्य इदानीं इदम् अयं श्वेतवर्णः। एष वर्णः यथा प्रकाशस्यापि तथैव वर्णो वा
अन्यो वा प्रकाशश्वेतः न ये सप्तवर्णाः मिलित्वा एकवर्णः श्वेतमिव अतः श्वेतदर्शनं भ्रान्तिः सप्तवर्णाः वस्तुतो विद्यन्ते तर्हि सप्तरूपाणि सन्ति सम्यक् एकवर्णो नास्ति एकवर्णं रूपाणि तु प्रकाशस्य एव प्रापर्टीस् प्रकाशेन no white is also another color so prakasha if you say beauty of the white is not there at all. that's okay. What I'm saying is these colors belong to the light, not to the substances. no not तर्हि but the quality of the substance is responsible for me to see that one particular color. अस्तु इदानीं प्रकाशः न पतितः वस्तु अस्ति कथं शक्येत निर्णेतुं स्पर्शेन रूपं शक्यते वा स्पर्शेन स्पर्शगुणः शक्यते स्पर्शेन रूपः गृह्यते वा कोऽपि मया स्पर्शः अनुभूतः इति वदति वस्तु अनुभूतम् इति वदति सर्वत्रापि तथैव रूपम् अनुभूतः इति न वदति वस्तु अनुभूतम् इत्येव वदति गुणाः कुत्र वदन्ति भो रूपं मया दृष्टं वा पदार्थः मया दृष्टः वा इति वदति चक्षुषा एव रूपं पश्य समीचीनं पदार्थस्य रूपं वा प्रकाशस्य रूपं वा इति विविच्यमाने अत्र कः निर्णयः अभवत् दोनों पृथक् यदि प्रकाशाश्रयं पदा वस्तु प्रकाशस्य विविच्य दर्श्यताम् महाराजेन उक्तस्य निर्णयः वर्णाः प्रकाशस्यैव गुणाः वेदाः किन्तु तस्य ग्रहणे वस्तु अपि अपेक्षितम् तदङ्गीकृतं वस्तु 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 नाम किं तत् वस्तु नाम इदानीं वस्तु नाम किमपि भवेत् किल वस्तु नाम किमपि तद् दृढम् इति स्पर्शगुणेन भवता उच्यते तर्हि दृढगुणे प्रकाशः पतति इति उच्यतां वा कथं भव स्पर्शगुणे प्रकाशः कथं पतति स्पर्शेन प्रकाशेन न स्पर्शेन वस्तु दृश्यते स्पर्शयोग्य this matter is सत्यम् अङ्गीकृतं यत् अत्र पश्यतु भोः यत् स्पृशामि तत्रैव रूपं पतति इति स्पर्शरूपयोः एकाधारत्वं भवता उच्यते मम प्रश्नः यत्र रूपं पतति यत्र स्पर्शो वर्तते तस्य आधारभूतम् एकमित्यत्र किं प्रमाणम् न भवति प्रमाणं नास्ति स्पर्शगुणेन किमपि स्पृश्यते स्पृशा लौकिकव्यवहारे वर्तते इति करिष्यामि इदानीं स्पृशामि एवं कुर्मः अन्धकारे एकं पदार्थं प्रयच्छामि इतोपि प्रकाशः न पतितः इदानीमेव स्पृष्ट्वा तस्य वर्णः कः इति वक्तव्यः न तथा इदं वस्तु प्रकाशे पतिते अनन्तरं कान् वर्णान् किरति कान् किं वर्णम् उपरि स्थापयति शक्यते वा वक्तुम् अनन्तरं भवता उच्यते प्रकाशे पतिते यो वर्णो दृश्यते सः अवशिष्टः इतरे वर्णाः अन्तर्भूताः इति अनन्तरं पूर्वमेव वक्तव्यं ततो यथा तर्कः भवति समीचीनः न अस्तु अग्रे गच्छामः अनेन किं कः सिद्धान्तः मतं अत्र निर्णयस्तु प्रकाशस्य रूपं वा वस्तुनः इति न शक्यते यदि प्रकाशस्य रूपं चेत् अनेकानि रूपाणि नैव दृश्येयुः यदि वस्तुनः रूपं वर्तते विना प्रकाशं कथञ्चित् दृश्येत तत्र अन्यः क्लेशः अस्ति प्रकाशः साधनं वस्तु आधारभूतम् इदानीम् अस्माकं दृष्टिः उलूकस्य दृष्टिः उलूकस्य रूपाणि गृह्यन्ते वा न शक्यते तस्य रूपाणि गृह्यन्ते वा केचन वदन्ति एकं रूपं गृह्यते न वयम् चक्षुः प्रविष्टाः एवं भिन्नभिन्नप्रकाशेषु यदि एकस्य वस्तुनः अन्यथा रूपं गृह्यते तर्हि किं वदामः तत्र निर्णयः न शक्यते अनन्तरं प्रकाशस्य एवं पतति चेत् एक्स्रे अपि प्रकाशः एक्स्रे अपि प्रकाशः अस्तु एवं पतति चेत् यथा प्रकाशपतनं यथा वृष्टिः जलबिन्दुः पतति
एवं निरन्तरं पठमानमस्ति, कान्स्टेण्ट् किमपि नास्ति अत्र, तर्हि किमपि रूपं स्थिरं नास्ति, तर्हि अन्यदन्यत् रूपम्, तर्हि अस्य रूपम् अन्य अद्य अस्मिन् क्षणे यत् पश्यामः तत् रूपम् अनुक्षणं नश्यति। समीचीनम्, एक्सलेण्ट्। तर्हि every screen is created. Every screen. One screen I am seeing, another after 1 and 15 seconds, another screen is coming, 1 and 15 seconds, another screen is coming. So which object I am seeing? विज्ञानं तु प्रतिदिनं नवीनं तथ्यम् आविष्करोति। एतावता कर्णे निर्णयः। न्यूटन् महोदयस्य काले आसीत् तदेव अधुना नास्ति, अग्रे गतम्। अस्तु, मम अन्यच्च प्रवाहः, अन्यच्च विषयः, प्रवाहे रूपसंज्ञा इति भवति, प्रवाहात् विना प्रकाशः इति अस्ति वा? नास्ति। एवं प्रवाहः नाम तेजसां राशिः एवं पतति, स च प्रवाहरूपेण वेगेन, महता वेगेन पतति, तर्हि तस्य रूपं लक्ष्यते इव। तत्रापि कणकणा वा अथवा एवं तरङ्गरूपेण वा कथमागच्छति इतोपि निर्णयो नास्ति। वदन्ति एवं, केचन वदन्ति प्रकाशः तरङ्गरूपेण प्रवहति, केचन वदन्ति अणुरूपेण आगच्छति, उभयथापि प्रक्रिया विद्यते। अस्तु, एवं एकस्य इन्द्रियस्य विषये एवं विकल्पः भवेत् चेत् तर्हि इन्द्रियाणां का गतिः? बहु कष्टम्। अस्तु, तस्मात् निरवयवम् अजं न अन्यथा कथञ्चन केनचिदपि प्रकारेण न विद्यते। इदानीम् अस्माकं क्लेशः कः इत्युक्ते, चैतन्यस्य सदृशं वस्तु अस्मिन् प्रपञ्चे किमपि नास्ति। चैतन्याकारणमेव, यथा गगनं गगनात्। चैतन्यम् अन्येन प्रमाणेन न दृश्यते। अत्र निदधातु चैतन्यमहं पश्यामि इति न शक्यते। एते कथञ्चित् यन्त्रेण ज्ञातुम् इच्छन्ति, तद् अस्मिन् जीवितेन इतः परं 1000 वर्षाणि गच्छेदपि चैतन्यं बहिर्न भवति। चैतन्यं सर्वस्य द्रष्टृ न तु दृश्यते। चैतन्येन चैतन्यमपि न शक्यते, अचेतनेन चैतन्यं द्रष्टुं न शक्यते। चैतन्यं स्वात्मानं स्वयम् अनुभवति इति अभ्युपगच्छामः। तदेव बहिरपि चैतन्यं वर्तते। यो मां पश्यति सर्वत्र, सर्वं च मयि पश्यति। इसको कैसे सत्यम्। इदानीम् एवं भवति, सर्वत्र इति लोकबुद्ध्यानुसारम् अत्र नामरूपेषु यो प्रत्ययः मनसि भवति, सर्वे अपि प्रत्ययाः चैतन्यमात्रमिति यः पश्यति, यो मां पश्यति सर्वत्र। इदं सर्वं चैतन्यात्मकम्, अत्र किमपि नास्ति इति इदं सर्वम् इति पदेनैव यदुक्तं तदेव गीतासु सर्वत्र इति उक्तं। सर्वत्र नामरूपेषु मां चैतन्यस्वरूपं ब्रह्म सर्वदा यः पश्यति, तो तत्र चैतन्यं च अन्यचैतन्यमपि पश्यति न। चैतन्य अत्र अनुमानभागः कः अस्ति? इदानीं किं भवति? बुद्धिगतं चैतन्यमेकं, स्वरूपभूतं चैतन्यमेकं। बुद्धिगतचैतन्ये एव दोषः। तत्रैव ज्ञानम् अज्ञानं संशय इत्यादि वर्तते। स्वरूपचैतन्ये किमपि नास्ति। इदानीं बुद्धिगतचैतन्येन विवेकेन सर्वत्र इदं यदस्ति चैतन्यमेव इति निश्चिनोति। सर्वं च मयि पश्यति, सर्वं तत्रैव कल्पितमिति पश्यति। तस्याहं न प्रणश्यामि, अदर्शनं न गच्छामि। सर्वत्र सः तिष्ठति, अदर्शनं कथं गच्छति? इदानीम् अत्र पश्यामि, एवं पश्यामि, अत्र अदर्शनं भवेत्। यत्र कुत्रापि पश्यति तदेव वर्तते चेत् कथम् अदर्शनं गच्छति? अस्माकं वेदान्तमतेन अदर्शनमेव नाशः, न तु अभावो नाशः। अभावः कस्यापि नास्ति। सतो अभावो नास्ति, असतः भावो नास्ति। अतः नाशशब्दस्य अदर्शनमात्रार्थः। नश्यति, अदर्शनं गच्छति। व्याकरणमपि तथैव। नश् धातोः तदन्यत् नश् धातोः कथं व्याकरणं? नश अदर्शने धातुपाठः भवति वा?
नश अदर्शन इत्येव धातुः नश अभावेन पाणिनिरपि चिन्तितवान् अदर्शनं लोभः इति सूत्रम् अदर्शनं लोभः इति व्याकरणसूत्रं तत् अदर्शनं नाम अनुच्चारणमित्यर्थः तत्र तथा न भवेयुः स्थितस्य वर्णस्य अदर्शनं नाम इदानीं प्रश्नः भवति वर्णः चक्षुषा दृश्यते वा श्रोत्रेण वा श्रोत्रेण किल इदानीम् अस्माकं अत्र एतत् नास्ति तत्र लेखितम् एतदस्य सुधाखण्डः कानिर् आनयति दर्शयिष अत्रैव वर्तते वा हा सा एवं लिखामि चेत् इदम् अक्षरम् इदं किम् अक्षरम् आ इति वस्तुतः एतद् अक्षरं न एषा रेखा देवनागरीलिप्याम् एवं लिखन्ति अक्षरं कदापि चक्षुषा ग्राह्यं न भवति यदि श्रोत्रग्राह्यम् अक्षरम् आ इत्युक्ते आ आ इति वदामि चेत् बालः पश्यति आ इत्युक्ते जिह्वा आ इत्युक्ते कण्ठः इति अन्यथा जानाति अत एव किं भवति अक्षरं मुखे उच्चार्यमाणम् अत्र अध्यारोप्य रेखासु अध्यारोप्य अयम् अकारः अ एष कः अ इति अध्यारोप्य उच्यते अत्रापि अध्यारोपापवादः वर्तते इति भाष्यकारः उदाहरति एषा संख्या एकमिति वदति एषा का संख्या एकम् इति एकं वा एतत् न एतद् एकमिति रेख एवं चेत् एकं नष्टं वा बृहदारण्यके एतद् वाक्यमस्ति यथा मसीपत्राद्यादानेन बोधनोपायत्वेन रेखासु निधाय इयम् अकारः इकारः इत्यादि उदिश्यते वस्तुतो अक्षरस्य रेखात्मकत्वं नास्ति एवं संख्यायाः अपि संख्या नाम का इत्युक्ते किम् उच्यते भवद्भिः उच्यतां संख्या नाम का संख्यायाः स्वरूपं किम् तद् विभागः उच्यते विभागः मास्तु स्वरूपं किम् इत्युक्ते विभागः यदि एवं दिनं नाम किं प्रातः मध्याह्नं सायाह्नम् इत्येव उच्यते चेत् दिनं न भवति दिनस्य स्वरूपम् उक्त्वा अनन्तरं विभागः वक्तव्यः संख्या नाम संख्यायाः स्वरूपं किम् इत्युच्यते अन्तःकरणे क्रियायां वा वस्तुनि वा अथवा काले वा वस्तुनि वा किमपि अध्यारोप्य आकलयति किल इदानीं गणितमस्ति वस्तुनि एवम् अत्र एकत्वसंख्या वर्तते इति एकत्वसंख्याविशिष्टकः पदार्थः एकः अतएव संख्याः संख्येये विधाय कल्प्यन्ते वस्तुतः संख्येयवस्तुनः भिन्नं न भवति एषः पुरुषः एकः इत्युच्यते तत्र एकत्वम् अध्यारोप्यते पुरुषे एकत्वमस्ति वा एकसंख्या वर्तते वा अत्र व्याकरणसूत्रे प्रातिपदिकार्थ लिंग परिमाणवचनमात्रे प्रथमा इत्यस्ति प्रथमसूत्रमेव क्लिष्टं तथा कथं प्रातिपदिकार्थः चषकः अत्र लिङ्गमपि वर्तते वचनं नाम संख्या वर्तते परिमाणं नाम एतत् परिणाम एतत् वदति किल परिमाणं नाम किम् उच्यते आकारः नाम एवं 1 लीटर् 2 लीटर् इति वदन्ति किल तत् अस्माकं परिमाणम् इति कन्नडभाषा अळते इत्यस्ति तत्र एवं भवति तत् भारः कियान् इति पृच्छति मेषर्मेण्ट् एकस्मिन्नेव वस्तुनि संख्या एतत् परिमाणः लिङ्गम् अनन्तरं पदार्थः द्रव्यम् एतत् सर्वं वर्तते एतेषु विद्यमानेष्वपि अस्य निर्देशे प्रथमा विभक्ति प्रयोक्तव्या इति तस्य सूत्रस्य अर्थः महान् क्लेशः प्रथमं सूत्रमस्ति किल प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा महता क्लेशेन बोध्यते तत्रापि समाससूत्रेपि तथैव समर्थः पदविधिः पदसम्बन्धी यो विधिः स समर्थाश्रितो बोध्यः वाक्यं तु वदामः अर्थः कः सामर्थ्यं नाम किम् इत्यादि चर्चा कश्चन क्लेशो भवति एवमेव अस्माकं किं भवति पदार्थज्ञाने किञ्चित् सौकर्यं शब्दविषयकं ज्ञानं चेत् शब्दं पुरस्कृत्य राजन् शब्दस्य अन्त्यं किम् इति उच्यते
राजन् शब्दस्य अन्त्यं किं न राज्ञः अन्त्यं किं न पुरुषस्य अन्त्यं नाम मरणं राजन् शब्दस्य अन्त्यं किम् इत्युक्ते तस्य अन्त्यं नकारः ओ अतः नकारान्तः टी किमिति पृच्छति टी इत्युक्ते अजन्त्यादि टी तर्हि ऋ आ ज अ न ओ एवं भवति अन्त्यः स्वरः कः अकारः तद् उत्तरो भागः न ओ अन् इति टी इति वदति बस् किलोपः वक्तव्यः किल एवं कथं तत्र क्लेशः कः इत्युक्ते शब्दानामेव विषयीकृत्य धारणमस्ति अदे व्याकरणे क्लेशः पदार्थश्चेदेवं शक्यते चक्षुषा द्रष्टुं शब्दानेव भवान् उपस्थाप्य पश्यति इदानीम् एकः वदति श्वयोमघो नाम तद्धिति इति सम्प्रसारः श्वा नाम नायि एतत् कुक्कुरः युवा नाम तरुणः मघवा नाम इन्द्रः एकः परिहासेन वदति काचं मणिं काञ्चन एकसूत्रे ग्रध्नाति बाला किमु तत्र चित्रम् अशेषविपाणिः एकसूत्रे श्वानं युवानं मघवानं मुखे एकस्मिन्नेव सूत्रे श्वानं युवानं मघवानं तेषां द्वितीया बहुवचने एवं सम्प्रसारणं भवति इति श्वयुवमघो नाम तद्धिते इति सूत्रं श्वानं श्वानौ शुनः मघवानं मघवानौ मघोनः युवानं युवानौ यूनः इत्यादि सम्प्रसारणं भवति इति सूत्रं शब्दस्य सम्प्रसारणम् इन्द्रस्य न कुक्कुरस्य किमपि न भवति तरुणस्य किं भवति युवा शब्दस्यैव सम्प्रसारणं तत्र अस्माकं शब्दस्य सम्प्रसारणं पदार्थस्य न कोऽर्थः इति कष्टं भवति अतः व्याकरणाध्ययनं बहु कष्टं सरलं न ततोपि कष्टं वेदान्तेषु अग्रे पदार्थाः वर्तन्ते मध्ये शब्दाः अन्ते प्रत्ययाः अस्माभिरुच्यते प्रत्ययमाश्रित्य अन्तःकरणप्रत्ययमाश्रित्य प्रत्ययान् पश्य इदानीं चैतन्यं लक्ष्यते यतः प्रत्ययाः सर्वदा चैतन्यगोचरा एव भवन्ति तदानीं प्रत्ययान् आश्रित्य इदं सर्वं नामरूपात्मकम् अन्तःकरणस्य प्रत्ययमात्रं तत् प्रत्ययं यत् चैतन्यं पश्यति एतदपि तदात्मकमेव चैतन्यादन्यत् प्रत्ययो नास्ति इति सिद्धान्तः अतएव प्रतिबोधविदितं मतम् इत्यादि उच्यते अत्र क्लेशः कः इत्युक्ते प्रत्यया एव विषयाः भवन्ति कष्टकरम् इदं लोके वक्तुम् अन्तःकरणस्य प्रत्ययं बहिः एवमस्ति इति दर्शयितुं शक्यते वा मम मनसि अहं किमपि चिन्तयामि मम मनसि कः प्रत्ययः वर्तते इति अन्येन ज्ञातुं शक्यते वा नैव कदाचित् न शक्यते तत्रैव निमग्नः अहम् एवं वेदान्तज्ञाने प्रत्ययानामेव विशेषतः स्वरूपनिर्धारणं क्रियते अत्र अग्रे गच्छामः एवं चैतन्यं मायया भिद्यते केनचिदपि प्रकारेण न भिद्यते इत्यर्थः तत्त्वतो भिद्यमाने तत्त्वतः नाम वस्तुदृष्ट्या वास्तविक्या दृष्ट्या यदि भेदं भवति चेत् किं भवति अमृतम् अजम् अद्वयं स्वभावतः सन् मर्त्यतां भजेत् अमृतम् अजम् अद्वयम् अत्र एकः न्यायः अस्ति यस्य यत् स्वरूपं न तत् कथञ्चिदपि भिन्नं न भवति मम प्रश्नः इदानीं वदामि क्षीरमस्ति दधि भवति इदानीं क्षीरस्य रूपं रुचिः भिन्ना दद्धः रूपं रुचिः भिन्ना क्षीरमेव दधि भवति इति एवं स्वीक्रियतां लोके दृष्टं किल इदानीं कारणं क्षीरं कार्यं दधि पूर्वस्मिन् दिने 1 किलो क्षीरम् आनीय अत्र निहितम् अपरस्मिन् दिने दधि भवति तदपि किलो केजि भारमित्येव चिन्त्यतां तत् न्यूनं वा अधिकं वा सविषयः भिन्नः अत्र रासायनिकक्रिया किं भवति इति प्रश्नः उभयत्र किलो भारमस्ति किलो भारं किं द्रव्यं क्षीरेपि तावदेव द्रव्यं दधनि अपि तावदेव इदानीम् उभयत्र यत् समानं तयोः कार्यकारणभावो वा उभयत्र यन्नास्ति अत्र यदस्ति अत्र यन्नास्ति अत्र यदस्ति अत्र यन्नास्ति तयोः कार्यकारणभावो वा इति प्रश्नः ज्ञातो वा क्षीरे मधुरा रुचिः अनन्तरं क्षीरे वासना भिन्ना क्षीरे स्पर्शः भिन्नः इति चिन्त्यतां दधनि अम्लः रुचिः दधनि आकारोपि भिन्नः इदानीं मधुराकारः एवम् आकारं भजति इति वदामः वा अथवा एतावत् द्रव्यमस्ति यावत् द्रव्यमस्ति अत्र यावत् द्रव्यमस्ति एतत्
प्रथमं द्रव्यं कारणम् अनन्तरं द्रव्यं कार्यमिति उच्यते वा? तदानीं किं भवति? कार्यकारणयोः अतिशयो नास्ति इति भवति। कुतः कारणम् इति उच्यते। यथा अन्यथा एवमुच्येत किमिति मधुरम् अम्लं भवति। कथं मधुरम् अम्लं भवति? न भवति। मधुरं चेत् अम्लं भवति वा? यदा शर्करा मधुरा तद् मधुरम् अम्लं भवति। क्षणं दृष्टस्यैव पुनः प्रश्नः। अत्र यदस्ति कार्यकारणभावः कस्य इति प्रष्टुं नैदृष्टेन कुर्मः इति व्यवहारे वयम् अङ्गीकुर्मः। अत्र तु तात्विकदृष्ट्या कार्यकारणभावः क्षीरगुणैः एते गुणाः आगताः इत्युक्ते एते नष्टा भवन्ति, एते गुणाः अपूर्वतया उद्भवन्ति, तयोः सम्बन्धः एव नास्ति। अत एव क्लेशः कार्यकारणभावे कथं ज्ञातव्यम्। अत्र स्वभावः एव वर्तते। स स्वभावः इदानीं प्रकाशस्य यः स्वभावः यत्र यत्र गच्छतु प्रकाशस्य स्वभावो नाम स्वरूपं तथैव भवति। अग्नेः औष्ण्यं स्वभावः। अग्नेः औष्ण्यं यत्र कुत्रापि गच्छतु कुत्रापि धीयताम् औष्ण्यमेव, किमपि अन्यं न भवति। स्वरूपम् अन्यथा न भवति इति सिद्धान्तः। इदानीं चैतन्यं किमस्ति? अमृतम् अविकारी निरवयवं। तत् कथं परिणमते? नैव परिणमते। अतः यदि परिणमेत म्रियेत। अतएव अत्र उक्तं तत्त्वतो भिद्यमानैः अमृतम् अजम् अद्वयं स्वभावतः सन्। स्वभावतो नाम स्वरूपतः इत्यर्थः। स्वरूपतः सन् मर्त्यतां व्रजेत् यथा अग्निः शीतताम् उष्णः शीततां गतः इत्युक्ते उष्णस्वरूपं शीततां न गतम्। अस्माकम् अनुभवेन उष्णः विरलं भवति चेत् शीतानुभवो स्यात्। उष्णेव शीतानुभवो भवति वा? न भवति। तच्च अनिष्टं स्वभाववैपरीत्यगमनं। स्वरूपस्य विपरीतभावः लोके कुत्रापि न दृष्टः। सर्वप्रमाणविरोधात् सर्वेषु प्रमाणेषु अयं विरोधः वर्तते। अतः अजम् अव्ययम् आत्मतत्त्वं माययैव भिद्यते। विकारो न भवति, दृष्टिमात्रभेदः भवति। अत एव अहं विज्ञानेपि कथयिष्यामि। यदि ते एकं वाक्यं वदन्ति वस्तुतः कस्यापि नाशो नास्ति किन्तु रूपान्तरं भजते इति वदन्ति, तत्तु द्वितीयं वाक्यं शुद्धं न। रूपान्तरं भजतीव इति वक्तव्यम्। अस्माकं दृष्ट्या रूपान्तरं दृश्यते, वस्तुतो शक्तिः तथैव वर्तते। तदानीं तत्र साधुत्वं। ते किं कुर्वन्ति? शक्तेर्नाशो नास्ति किन्तु अन्यत् रूपं भजते। अन्यत् वस्तु इत्युक्ते रूपमेव। इदानीम् अस्माकम् इदानीं यथा एतदस्ति किल पेट्रोल् अत्र अस्ति, अत्र निहितं। क्षणेन किं भवति? रूपान्तरं भजते। वयं वदामः पेट्रोल् नष्टमिति व्यवहारदृष्ट्या। सः वदति नैव नष्टम्, अत्र स्थितं रूपान्तरं गतमिति। रूपान्तरं मध्ये पेट्रोल् नाम किं? पूर्वरूपं वा उत्तररूपं वा? उभयोः यदस्ति तत् समानं वा? एनर्जि चेत् समानं। तर्हि एनर्जि अत्रापि एनर्जि एव तत्रापि एनर्जि एव। तर्हि एनर्जि अन्यत् कुत्रापि न गतम्। अतः रूपान्तरम् एनर्जेः अस्ति इति न वक्तव्यम्। एनर्जि इति अहं विभक्तिं योजयामि, किन्तु तत्र रूपान्तरं भवति इति न। रूपान्तरं भवतीव। अस्माकं दृष्टिदोषेण तथा गम्यते। तदानीं साधु। रूपान्तरं वस्तुएव भजते इति उच्यमाने नैव भवति। एकस्य स्वरूपं यदस्ति अन्यत् रूपं न कदापि भजति। स्वरूपस्य अनपायत्वात् स्वरूपं भिन्नं न भवति। एषः सिद्धान्तः। एकस्य वस्तुनि पारमार्थिकवस्तुः अन्यत् रज्जुर्वा मृद्वा तस्य कश्चन विकल्पः, तस्य विकल्पस्य पुनः विकल्पः भवति। विकल्पाद्विकल्पः आधारः भवति किल विकल्पः। अस्माकम् इदानीं किं वदति? एते महिलाजनाः वदन्ति अहं नेक्लेस् दत्त्वा कङ्कणानि निर्मितवती इति वदन्ति। तत् नेक्लेस् कङ्कणं भवति वा सुवर्णः कङ्कणं भवति वा? आकारेण आकान्तरं नोपद्यते, मूलवस्तुना सर्वे आकाराः उपद्यन्ते। यथा अद्वैतसम्प्रदाये केशादिसम्प्रदाये उच्यते ब्रह्मणः विवर्तं जगत्। विवर्तं नाम तत् जानामि। किन्तु अज्ञानमपि
तु परिणामः एव अङ्गीक्रियते। ब्रह्मण विवर्तन नाम ब्रह्मैव तथैव वर्तते अन्यथा इव अवभासते इत्येव अर्थः। परिणमते इत्यर्थः न विवर्तवादे ब्रह्मण अहं वदामि मूल अविद्यायाः पञ्च तन्मात्राणां अव्याकृतस्य पञ्चमहाभूतानि ततः पञ्चीकरणेन स्थौल्यम् इदं परिदृश्यमानं जगच्च इति रूपेण तत्र पुनः परिणामः नाम अस्तु उच्यताम् अग्रे। तस्मात् विकल्पस्य पुनः विकल्पः परिणतिः भवति चेत् न न न इदानीम् आपणात् पिष्टम् आनयति पिष्टं पिण्डं करोति पिण्डम् एवं कृत्वा रोटिकां करोति इदानीं पिष्टेन रोटिका इत्युच्यते वा पिण्डेन रोटिका इत्युच्यते वा मध्ये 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 अतएव आ अन्ततो विकारात् एकमेव ब्रह्म तेन तेन रूपं भजति वा न तु भजते इति न परिणमते इत्युक्ते परिणमत इव आकाशात् वायुः इत्युक्ते आकाशरूपं ब्रह्म वायुरूपेण आभाति इत्यर्थः। वायोरग्निः इत्युक्ते वायुरूपं चैतन्यम् अग्निरूपम् आपन्नमिव दृश्यते। अग्नेः आपः इत्युक्ते तत् सर्वत्रापि तदनुदृश्यते। एवं यद् मूलं वस्तु तस्यैव रूपं लभ्यते वक्तव्यं। विकल्पात् विकल्पान्तरम् उत्पद्यते कुत्र दृष्टान्तः कुत्रापि नास्ति किल। मध्ये एतये अव्याकृतस्य अविद्या इति नाम दत्तं क्लेशाय। अव्याकृतप्रक्रिया एव मल्लाधिकारिणः। अव्याकृतं पदार्थः तद् कल्पितः पदार्थः तच्च परिणमते अस्तु इति कुर्मः दोषाय न भवति किन्तु अविद्याकल्पितत्वं सर्वत्र वक्तव्यम्। अध्यासनकल्पितम् अस्तु परिणमते परिणामप्रक्रिया आश्रयेण अध्यारोपप्रक्रिया कार्यकारणक्रममाश्रित्यापि उच्यते। अध्यारोपापक्रिया उपदेशक्रमः कार्यकारणप्रक्रियायाम् अध्यारोपापवादः वर्तते। जगत् सृष्टिः कथं जाता इत्यादि प्रश्ने सन्ति श्रुतिवाक्यानां सङ्गमनावसरे कथं तत्र कार्यकारणप्रक्रियामाश्रित्य अध्यारोपक्रमः विकारस्य विकारः नाङ्गीक्रियते। विकारः यदि नाङ्गीक्रियते सत्यं तर्हि कथं कार्यकारणप्रक्रियामाश्रित्य अध्यारोपः प्रवर्तनीयः शक्यते किल। इदानीं प्रथमतः चैतन्ये कारणत्वम् अध्यारोप्यते चैतन्यमेव अस्य सर्वस्य कारणम् इति। यद्यपि किमपि नास्ति कार्यं तथापि चैतन्यं कारणमिति अध्यारोप्यते। ततः चैतन्यमेव प्रथमतः अव्याकृतरूपेण एवं रूपेण आभाति। अव्याकृतरूपेण आभाति इति यत् चैतन्यं तदेव चैतन्यं पुनः अन्यथा अन्यथा उपासते शक्यते किल। कल्पनया कल्पान्तरम् उत्पद्यते इति उच्यमाने इदानीम् एका प्रथमकल्पना व्याकरणम् अनन्तरम् आकाशकल्पना कल्पना नाम तादृश आभासः शक्यते। भवदीयं वचनं असाधु इति न वदामि किन्तु भ्रान्तिर्भवति। किं भवति आकाशादेव वायुरुत्पन्नः वायोरेव अग्निरुत्पन्नः इत्युक्ते तत्र तत्र भाष्यकारैः तत्र एकं वाक्यं पश्यतु तदैक्यता न हन्त इमास्तिस्रो देवताः सेयं देवता ऐक्यता हन्त इमास्तिस्रो देवताः अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी तत्र तिस्रो देवताः इति तेजोबन्धानां देवताशब्दः चैतन्यवाचकशब्दः। सेयं देवता इति चैतन्यस्य देवताशब्देन निर्देशः। सर्वत्रापि तदेव चैतन्यम् अचेतनं कुत्रापि नास्ति। अस्माकं प्रतिज्ञा एतावता ईश्वरस्य अचेतनम् अस्मिन् प्रपञ्चे न शक्यते दर्शयति। सर्वत्र चैतन्यमेव यत् चैतन्यमेव भवता कल्प्यते एवम् अचेतनं चेतनम् इदमेवम् इति कल्प्यते। कल्पनायास्तु निरङ्कुशत्वात् एवमेव कल्पना करणीया इति नास्ति। अदेव निर्विलक्षणत्वादस्य तथात्वञ्च शब्दात् इति एकं सूत्रमस्ति। तत्र सः किं कृतवान् बहु सम्यक् अस्ति तत् सूत्रम्। अस्मिन् जगति सर्वं चैतन्येन उत्पन्नत्वात् चैतन्यात्मकमेव न किञ्चित् अचैतन्यमस्ति इति प्रतिज्ञा कृतवान्। चैतन्येन अनन्वितं किमपि नास्ति इति प्रतिज्ञावाक्यम्। इदानीं तस्य प्रतिवचनं प्रत्याक्षेपः करणीयः। इदं जगत् सर्वं पक्षे प्राप्तं
जगद्विना अन्यत् एकं विहाय पश्यतु इदम् अचेतनं चेतनानोत्पन्नमिति दृष्टान्तः कथं दीयते प्रत्याक्षेपो नास्ति यतः सर्वं जगत् चैतन्येन उत्पन्नमिति प्रतिज्ञा जगद्विहाय अन्यत् एकं वस्तु दृश्यते वा अतएव अस्माकं मतेन सर्वत्र सर्वदा चैतन्यात्मकत्वम् अङ्गीक्रियते किन्तु लोके व्यवहारे यथा वर्तते एतानि अचेतनानि उपविष्टाः चेतनाः इति तत् लोकप्रसिद्धम् अनुज्यते तत् नास्ति अजम् अव्ययम् आत्मतत्त्वं मायैव विद्यते न परमार्थतः तस्मान्न परमार्थसद्वैतम् इत्येवम् उक्तम् इतः परं भाष्यकारः सङ्ग्रहेण गच्छति विस्तरेण न एवं मायया चैतन्यम् अनेकधा रूप्यते नाम कल्प्यते इत्यर्थः अजातस्यैव भावस्य जातिमिच्छन्ति वादिनः अजातो ह्यमृतो भावो मर्त्यतां कथमेष्यति ये तु पुनः केचित् उपनिषद्व्याख्यातारः ब्रह्मवादिनः वावदूकाः अजातस्यैव आत्मतत्त्वस्य अमृतस्य स्वभावतो जातिम् उत्पत्तिमिच्छन्ति आत्मतत्त्वं चैतन्यं वस्तुतः परिणमते इत्येव इच्छन्ति परमार्थतः एव तेषां जातं चेत् तदेव मर्त्यताम् इष्यति यदि अन्यद्रूपं भजते पूर्वरूपं त्यजति तर्हि तस्य पूर्वरूपस्य मरणं कथं मर्त्यो नाम मरणधर्मी इत्यर्थः इदानीं क्षीरं दधिरूपं भजते क्षीरं मृतं दधि उत्पन्नम् एकदा विकारः अङ्गीक्रियते तर्हि पूर्वरूपं किं भवति मृतं भवति नष्टं भवति मृतं भवति उत्तररूपम् आविर्भवति एवं चैतन्यम् अन्यद्रूपं भजते इति उच्येत चैतन्यं मृतं गतं तस्य स्वरूपं स्वभावः गतः अतएव अस्माकं कुत्रापि परिणामः नाङ्गीक्रियते परिणमत इव भवतः कल्पनया तदेव वस्तु तथैव वर्तते भवान् चिन्तयति परिणमते इति न किञ्चित् परिणमते परिणामवादः वेदान्तिनां दृष्टः किन्तु मन्दप्रज्ञानां कृते कुत्रचित् उच्यते स एव तथा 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 परिणमते किमस्ति अभिन्न निमित्तोपादानवादः इत्यादिकमस्ति विवर्तवादः तत्तु अन्यत्र इच्छन्ति परमार्थमेव तेषां जातं चेत् तदेव मर्त्यतामेष्यति अवश्यं स च अजातः हि अमृतः भावः स्वभावतः सन् आत्मा कथं मर्त्यतामेष्यति कथञ्चन मर्त्यत्वं स्वभाववैपरीत्यम् एष्यति इत्यर्थः यदि अमृतं मरणधर्मी न तन्मरणधर्मी भवति इति कथं वा शक्यते वक्तुं न भवति नाम अतएव अग्रिमसूत्रे अग्रिमश्लोके न भवत्यमृतं मर्त्यं न मर्त्यम् अमृतं तथा प्रकृतेरन्यथा भावो न कथञ्चित् भविष्यति एकं वस्तु वर्तते तदमृतम् अमृतं नाम मरणधर्मी न तद् मरणधर्मी भवति वा न भवति यन्मर्त्यं तदमृतमपि न भवति इदानीं मर्त्यमिति लोकप्रसिद्धिमनुज्य अस्माकं दृष्ट्या मर्त्यं किमपि नास्ति सर्वम् अमृतमेव कुत्रापि मरणं नास्ति यदा जन्म नास्ति तर्हि कस्यापि मरणं नास्ति अस्माकं मरणं भवतां मरणं न भवति भयं भवति अस्माकं मरणं नास्ति कथमेतत् इत्युक्ते स्वरूपं तादृशमस्ति यत् स्वरूपं न म्रियते तस्मिन् स्वरूपे वयम् अहमस्मि इति धारयामः तदानीं भवतां मरणं नास्ति यत्तु सर्वदा मृतमेव तत्र अहमस्मि इति धारयति तर्हि मृतमेव भवति तदापि मरणं नास्ति मर्त्यताम् अनुभवन्निव भवति एवं न भवत्यमृतं मर्त्यं न मर्त्यम् अमृतं तथा प्रकृतेः नाम वस्तुनः स्वरूपस्य अन्यथा भावः परिणामः चेञ्जिङ्ग् इति वदन्ति किल न कथञ्चित् भविष्यति कस्यापि वस्तुनः चेञ्जिङ्ग् नास्ति तर्हि लोके दृश्यते नाम अस्माकं कल्पनया दृश्यते एकः उक्तवान् सर्वोऽयं प्रपञ्चः सर्वदा वर्णमन् वर्तते इति सैन्टिस्ट् अन्यः उक्तवान् सर्वदा मूव्मेण्ट् अस्ति चलनमेव इति इदानीम् अस्य वाक्यस्य निर्णयः सर्वे प्रपञ्चे वस्तुनः परिणमते वा अथवा एवं परिणामं पश्यन् एकम् अपरिणामी वर्तते वा सर्वं चलते इत्युक्ते अचलनात्मकम् एकं वस्तु अस्ति इति अर्थो वा सर्वं सर्वदा चलते इत्यर्थो वा कथं भवति अपरिणामी अस्ति चलनरहितम् अस्ति तर्हि यत् चलनरहितम् अपरिणाम तदेव ब्रह्म तस्मिन् परिणामः कल्प्यते वस्तुतः परिणामः कुत्रापि नास्ति कुत्रापि ईषदपि चलन् नास्ति वयं वदामः
चैतन्यस्य प्रधानसचिवः सर्वाधिकारी कः इति जानाति वा? प्राणः। महान् क्लेशः। प्राणः नाम पदार्थः अस्ति किल, स कः इत्येव न शक्यते। प्राणः अन्तः वर्तते वा? वर्तते। तत् स्पष्टुं शक्यते वा? भवतः प्राणः अस्ति, तस्यापि प्राणः अस्ति। कथम् अनुभूयते प्राणः? केन प्रमाणेन अनुभूयते? चक्षुषा वा? न। स्पर्शेन वा? न। कथं तर्हि अनुभूयते? क्रियया अनुमीयते। श्वासोच्छ्वासो वर्तते, अन्ततः एनर्जी रूपः प्राणः वर्तते। अहं प्राणोऽस्मि इति सामान्येन प्राणः अत्यन्तं प्रियः अस्माकं प्राणो वर्तते। स प्राणे एवं चेष्टते। किन्तु भाष्यकारः कथयति चैतन्यस्य छाया, छाया नाम पुरुषस्य यथा छाया तथा चैतन्यस्य छाया प्राणः। वस्तुतो प्राणः इति नास्ति, चैतन्यमेव तथा अवभासते। इदानीं प्राणः अपगच्छति वा चैतन्यम् अपगच्छति वा इति पृष्टे चैतन्यस्य अधीनः प्राणः। चैतन्यं किं? जीवः। जीवस्य स्वरूपं किं? चैतन्यं। प्राणः क्रियात्मकः, तस्य बुद्धिर्नास्ति। बुद्धिर्नास्ति नाम चैतन्यं नास्ति, केवलं कार्यं करोति। श्वासोच्छ्वासं वा अनन्तरं पम्पिङ्ग् तत् करोति, रक्तसञ्चालनकार्ये एवं तावदेव। अतएव प्राणविषये अस्माकं बुद्धिः न प्रभवति। हृदय एवं माभूत्। प्राणमय आत्मा कथम् अनुभूयते? प्राणमयः आत्मा अनुभूयते इत्युक्ते अस्माकं इदानीं गमनकाले निःशक्तिर्भवति, मम उद्धर्तुं शक्तिर्नास्ति इति वयं वदामः किल। तदानीं सः यदा पञ्चकोशप्रक्रिया जानामि अहं प्राणमयशब्दस्य प्राणे तादात्म्यं यदा गतः इति क्रियाशक्तिरस्ति किल, एनर्जि। इदानीं तत्र भारः वर्तते। भारस्तु केन प्रमाणेन गृह्यते? भारः एवं आकर्षति कञ्चन। आकर्षणकाले तस्य शक्तिरस्ति इति वयं वदामः। शक्तिः एवम् आकर्षति किल, स शक्तिः केन प्रमाणेन गृह्यते? चर्मेन्द्रियेण वा अथवा नरद्वारेण वा? कथं ज्ञायते? ओ सः महाशक्तिमान् दृढवान् इति वदन्ति। स शक्तिः केन अनुभूयते इति निर्णये शक्यते वा? एवमेव प्राणस्यापि तथैव। इदानीं ज्वरः आगतः इति चिन्त्यताम्। ज्वरकाले आण्टिबयोटिक् प्रयच्छन्ति, तदानीं चलितुमेव न शक्नोति। यो मम शक्तिरेव नास्ति इति वदति। कथम् उक्तवान्? केन अनुभवेन उक्तवान् सः? अस्माकं शक्तिरस्ति शक्तिर्नास्ति इति अनुभवेन गम्यते, तत्तु इन्द्रियद्वारा न शक्यते। अतः प्राणस्य अस्तित्वं कष्टं ज्ञातुं। सूत्रकारोपि न वायुक्रिये पृथगुपदेशात् इति प्राणस्य स्वरूपम् उक्तवान्। वायुरपि न। वायुः इन्धनं कस्य? प्राणस्य। क्रियापि न, तस्य अभिव्यक्तिः। क्रिया नाम श्वासोच्छ्वास क्रिया। क्रियया ऊह्यते, वायुरिन्धनं गच्छति, स च प्राणः शक्तिरूपः अन्तः वर्तते। कुत्र वर्तते इति एवं कृत्वा न शक्यते द्रष्टुं। यदा इदानीं विद्युत् प्रवहति, विद्युत् कुत्र अस्ति? विद्युतः अनुभवः कथमिति स्पृशति चेत् जानाति। विद्युत् स्पर्शः इदानीं स्पर्शगुणेषु एवं चिक्कणमस्ति, नैस् इति वदन्ति, अनन्तरं रूक्षमस्ति, तस्यापि अनुभवो वर्तते, उष्णमस्ति, शीतमस्ति। विद्युत्स्पर्शः भवति किल, तत् कथम्? उष्णो वा शीतं वा? ईषत् बहु मास्तु, ईषत् विद्युत् बहु विद्युत् चेत् मरणं भवेत्, तन्मास्तु। ईषत् किञ्चित् विद्युत् 10 वोल्टेज् वा 5 वोल्टेज् वा किञ्चित् स्पृशति, किं वदामः वयं? झुम् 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 इति भवति इति वदामः, ज्ञायते किल। तदानीं विद्युत्स्पर्शेन ज्ञायते। प्रवाहः अस्ति किल, जलप्रवाहः मध्ये एवं हस्तं स्थापयति, तत्र कश्चन अनुभवो, जलानुभवो न, वेगानुभवो भवति। स एव प्रमाणमिति अस्माकम् उदाहरणं। प्राणस्य कथं गम्यते इत्यत्र अनेके दृष्टान्ताः उक्ताः। कष्टं, ममापि इतोपि निर्णयः नास्ति। भवन्तः स्वानुभवेन अन्यथा कथयन्ति चेत् अङ्गीकरिष्यामि। प्राणानुभवः देहे वर्तते। अहम् उत्तिष्ठामि, अहं चलामि, अहं धावामि इति वदामि किल, प्राणशक्तिः किल, अन्यथा कथं भवति? किन्तु स प्राणशक्तिः चैतन्येन अनुविद्धा। चैतन्यं तत्र प्रत्यहं सपोर्ट् करोति। किं UPS मध्ये यथा इन्चार्ज् भवति, तथा चैतन्यस्य शक्तिः प्राणे इन्चार्ज् भवति। प्राणस्य केवलं शक्तिः इन्चार्ज् भवति।
मनसि ज्ञानशक्तिः चालु भवति तदुभयमपि एषः प्रातःकालादारभ्य ये करोति पुनः रात्रिं सन्ति अस्तु प्रकृतेरन्यथा भावो न कथञ्चित् भविष्यति इति उक्तम् अग्निरिव उष्णस्य इदानीं पुनः स एव उक्तस्यैव कथनं स्वभावेनामृतो यस्याभावो गच्छति मर्त्यतां कृतकेनामृतस्तस्य कथं स्थास्यति निश्चलः इदानीं यस्य पुनर्वादिनः निश्चलः अथवा निश्चलाः निश्चलः निश्चलः न निश्चलः यस्य पुनर्वादिनः स्वभावेन अमृतो भावः तत्र भावशब्देन पदार्थः इत्यर्थः यः पदार्थः स्वभावेन अमृतः अमृतो नाम मरणरहितः विकाररहितः चेञ्ज्लेस् चेञ्ज् एव न भवति तद् मर्यादां गच्छति इति भवान् अङ्गीकरिष्यति गच्छति परमार्थतो जायते नाम विकारो भवति यस्य विकारो नास्ति तस्यापि विकारो भवति इति वादी अङ्गीकरोति तर्हि कृतकेन अमृतत्वं कथं वा निश्चलो भवति इदानीम् अहं जातः अहं सम्यक् प्रयत्नं कृत्वा अमृतो भविष्यामि चेत् प्रयत्नेन अमृतो भवति वा स्वभावेन यस्य अमृतत्वम् अस्ति स च विकारेण निश्यति इति भवता अङ्गीक्रियते अनन्तरं प्रयत्नेन उपासनया वा कर्मणा वा कृत्वा जीवः अमृतो भवति कथम् अमृतं भवति कृतकेन नित्यत्वं साध्यते वा कृतकं सर्वम् अनित्यं तत्र उक्तं किल नास्ति कृतः कृतेन तदेव एवं वदति तस्य प्रागुत्पत्तेः स्वभावः स्वभावतः अमृतः इति प्रतिज्ञा मृषैव कथं तर्हि कृतकेन अमृतः तस्य स्वभावः कृतकेन अमृतः कृतके नाम कृत्रिमेण इत्यर्थः कृतकशब्दः कर्मणा यद् निर्मितम् इदं कृतकं कर्मणा निर्मितम् इदमपि कृतकं यद्यत् कर्मणा निर्मितं सर्वं कृतकं कर्मणा निमित्तस्य नित्यत्वं नास्ति अमृतत्वमपि नास्ति यद्यत् कर्म इदं भवनं कर्मणा कृतं भवेत् 100 वर्षाणि तथापि अन्ततः अनित्यमेव यद्यत् कर्मणा अस्मिन् लोके निर्मितं सर्वस्य अनित्यत्वम् अभ्युपगतं नास्य कृतः कृतेन इति वाक्येन अनुभवोऽपि तथैव वर्तते एवं यदि भवान् वादी अमृतं स्वरूपं मर्त्यतां गच्छति इति भवान् वदति अमृतं ब्रह्म अथवा अमृतः परमात्मा एवं विकारापन्नः जगद्रूपं भवति भजते इति उच्येत तर्हि अस्य जगतः जीवः प्रयत्नेन अमृतत्वं प्राप्नोति वा नैव स कथं स्थास्यति निश्चलः अमृतस्वभावतया न कथञ्चित् स्थास्यति आत्मजातिवादिनः इत्युक्ते आत्मजन्मवादिनः इत्यर्थः आत्मनः जन्म वर्तेति सर्वथा अजं ब्रह्म अजं नास्त्येव यदि आत्मा चैतन्यं जायते इति अङ्गीक्रियते तर्हि अजं किमपि नास्ति अमृतं किमपि नास्ति सर्वमेतत् मर्त्यम् अतः अनिर्मोक्षप्रसङ्गः तस्य मतेन मोक्ष एव न भवति अमृतत्वप्राप्तिर्न भवति इत्यर्थः अत एव वयम् एकं कुर्मः एकं ब्रह्म नित्यं तथैव वर्तते तर्हि विकाराः कल्प्यन्ते मायया विकाराः आत्मनि नास्ति अनात्मनि नास्ति अनात्मानः न सन्ति तत्र विकारो नास्ति केवलः आत्मा वर्तते स विकारवान् न अतः विकाराः चेञ्ज् कुत्र अस्ति इति पृष्टे वयं किं वदामः कल्पनायाम् अस्माकम् एकं ब्रह्मास्त्रं यदि गरं गृह्णाति तदानीम् एवं वदामः अविद्याकल्पितं गतम् अविद्या न मिथ्याज्ञानेन कल्पितं सर्वत्रापि एवं भाष्यकारः कथयति इति भोक्तृत्वं कस्य बुद्धेर्वा चैतन्यस्य वा इति पृच्छति बुद्धिस्तु अचेतनः तत्र भोक्तृत्वं नास्ति आत्मा तु असङ्गः अविकारी तत्रापि भोक्तृत्वं नास्ति कुत्र अस्ति अविद्याकल्पितं भोक्तृत्वं ब्रह्मास्त्र कथम् यत्र यत्र पृच्छति सर्वत्रापि इदानीं नामरूपात्मिका माया कथम् उद्गता इति पृच्छति ब्रह्मणः उद्गता किल नामरूपं जगति यदि कथञ्चित् एवं परिवर्तते वा न अविद्याकल्पिता माया गतं परं वार्ता नास्ति अतएव यत्र यत्र भगवान् शङ्करः अन्यथा किमपि कष्टं भवति ब्रह्मास्त्रं प्रयुङ्क्ते किं तन्न ब्रह्मास्त्रं सर्वम् अविद्याकल्पितम् अध्यासेन कल्पितम् उत्तमं ततः परं किमपि वक्तुं न शक्यते तत्र मम गोष्ठ्याम् एकमस्ति आसीत् एकं परिवर्तते चेत् बहूनि भवेयुः इदानीम् एतदेवं अयः एवं परिवर्तते चेत् स्वभावेन भवति वा यन्त्रे किल कस्य एवं भवेत् परिवर्तनम् एकमेव न भवति इति प्रधानवादी आक्षेपति
अद्वितीयं चैतन्यम् एकमस्ति तत् कथं परिवर्तते नैव परिवर्तते बहवः अस्माकं तु बहवो गुणाः सन्ति चेष्टया वा कथञ्चित् परिवर्तनं भवति भवतः परिवर्तते परिणामो न भवति तदानीं तैरुक्तं क्षीरादिवत् क्षीरम् एकमेव परिणमते हो न उष्णसाहाय्यम् उष्णेन त्वार्यते उष्णः न परिणमते क्षीरमेव परिणमते एकमेव परिणमते अथवा हिमालये जलं हिमखण्डेन परिणमते अन्यत् किं साहाय्यमस्ति किमपि साहाय्यं स्वयम् एकमेव परिणमते एवम् अद्वितीयं चैतन्यं परिणमते इत्युक्तम् तदानीं स पुनः आक्षिपति तत्र सावयवं वस्तु क्षीरं सावयवं जलं च सावयवं भवतः ब्रह्म निरवयवं यदि परिणमते ब्रह्म नश्यति अथवा नैव परिणमते किमुच्यते भवतः वयं तु वदामः ब्रह्म परिणमते तथैव वर्तते इदं वो विरुद्धम् इति समुच्यते ब्रह्म परिणमते किन्तु तथैव वर्तते कथं भवति अविद्याकल्पितेन चुप रहो अविद्याकल्पितेन नाम इदानीं किमपि कर्तुं न शक्यते विद्या अध्यासेन कल्पितं यत्र यत्र कष्टं भवति तत्र ब्रह्मास्त्रं प्रयुज्यते सर्वत्रापि सूत्रभाष्ये पश्यतु भवान् अविद्या इदानीम् अन्यत् उच्यते सः शारीरः इति उच्यते ब्रह्म इति उच्यते शारीरः न अत्र ब्रह्म प्रतिपाद्यते सूत्रकारः कथयति किमेवं शारीरः न ब्रह्म इति वदति शारीरब्रह्मणो भेदो अस्ति वा इति पृच्छति सत्यं शारीरः संसारी ब्रह्म असंसारी शारीरस्य एवं देहादिसंसारः तत्त्वमसि इति उपदिश्यते सत्यं शारीरः ब्रह्मणो अभिन्नः पूर्वं भेदः किमेवं भवेत् अविद्याकल्पित उपाधिसम्बन्धः यदा कष्टं भवति अविद्याकल्पितः उपाधिः वर्तते जीवस्य ब्रह्मणा तथा नास्ति अतः शारीरस्य जीवात्मनो एकत्वं यत्र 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 प्रश्ने अतीव क्लिष्टं भवति तदानीम् एतदेव उत्तरं सर्वत्र अध्यासकल्पितम् अतएव प्रथमतः अध्यासनिरूपणं कृतम् अग्रे सर्वत्र प्रयोक्तव्यमिति वस्त्रं निर्माय किल यथा ब्रह्मास्त्रं निर्माय स्थापयन्ति यदा अपेक्षते तदा प्रयुज्यते अध्यासभाष्ये सम्यक् अध्यासनिरूपणं कृत्वा स्थापितवन्तः पुनः पुनः पृच्छतु तदा वदति तत्कृतेन दोषेण गुणेन वा अणुमात्रेणापि न सम्बध्यते इति वदति तथा विद्याकल्पितत्वात् ब्रह्मणि आरोपयन्ति ब्रह्मसम्बन्धं न दोषमारोपयन्ति तदपि न तदा तत्कृतेन दोषेण गुणेन वा अणुमात्रेणापि न सम्बध्यते सर्वं तत्र अध्यासभाष्ये सङ्गृह्य उक्तवान् अन्ततः एतदेव ब्रह्मास्त्रं भविष्यति इति अत एव वयं वदामः अध्यासभाष्यं यदि सम्यक् ज्ञातं सर्वे वेदान्ताः ज्ञाता एव अन्यत् किमपि ज्ञातव्यं नावशिष्यते तत्रैव अस्माकं क्लेशो भवति अस्तु ननु अजातिवादिनः सृष्टिप्रतिपादिका श्रुतिः न सङ्गच्छते बाढं विद्यते सृष्टिप्रतिपादिका श्रुतिः अजातिवादिनः नाम जन्मरहितं ब्रह्म इत्युक्ते तथैव वर्तते सृष्टिप्रतिपादिका श्रुतिः जायते इत्यस्ति एवं श्रुतिर्वर्तते विद्यते सृष्टिप्रतिपादिका श्रुतिः सा तु अन्यपरा नाम विज्ञानात्मजीवात्मनो जीवात्मपरमात्मनो ऐकात्म्यपरा सृष्टिः तदेव पूर्वत्र उक्तम् उपायस्सोवताराय च्यवोचाम इति उक्तम् तथापि इदानीं पुनः आक्षिपति इदानीम् उक्तेपि परिहारे पुनश्चोद्यपरिहारो पुनः एकः चोद्यं नाम आक्षेपः आक्षेपपरिहारो पुनः कल्पयति विवक्षितार्थं प्रति सृष्टिश्रुत्यक्षराणाम् आनुलोम्यविरोधशङ्का मात्रपरिहारार्थौ चोद्यपरिहारौ विरोधशङ्का मात्रपरिहारार्थौ सृष्टिश्रुतिर्वर्तते किल अक्षराणां नाम पदानां किल अस्माकं भाषे अक्षरं नाम लेटर् भाष्ये अक्षरं नाम लेटर् न अक्षराणां नाम पदानाम् इदानीं पदानाम् अर्थः यदि आत्मन आकाशसम्भूतः इति पदानाम् अर्थः वर्तते भवान् किं कथयति आत्मा न जायते तथैव तर्हि श्रुतेः पदस्य अर्थः किं जायते इत्यस्ति आकाशः आत्मनः जायते अक्षरं कथयतु भो अक्षरार्थम् अनन्तरं भवतः तात्पर्यार्थं कथयतु ओ तथा न सर्वं ब्रह्म इति तत्तु तात्पर्यम् अनन्यत्वं तात्पर्यं
अक्षरपदार्थं कथयतु भवान् इति आक्षेपते। तदर्थम् इदानीम् अयं श्लोकः। अयं श्लोकः बहु उत्तमः वा? अत्र मम आश्चर्यं, भगवान् गौडपादः शङ्करः समग्रे प्रपञ्चे उत्पत्तिर्नाम का इति चिन्तितवन्तः। उत्पत्तिः इत्युच्यमाने कथं भवति उत्पत्तिः? तत्र किमपि उत्पन्नमिति वदन्ति, इदम् उत्पन्नम् इदम् उत्पन्नम् इति। का नाम उत्पत्तिः अस्मिन् श्लोके वर्तते। भूततो वापि सृज्यमाने समाश्रितिः निश्चितं युक्तियुक्तं च यत्तद्भवति नेतरत्। अत्र भूततः नाम परमार्थतः इत्यर्थः, अभूततः नाम कल्पनया इत्यर्थः। परमार्थतः सृष्टिर्भवति चेदपि सृष्टिवाक्यस्य अर्थः भवति, अपरमार्थतः कल्पनया सृष्टिर्भवति चेदपि सृष्टिवाक्यस्य अर्थः भवति। यथा अहं दृष्टान्तं कथयामि, वाक्यस्पष्टीकरणम्। अत्र टीवी अस्ति, बालः धावति, अत्र एकः उक्तः टीवीं पश्यति, ओ बालः धावति इति वदति, वस्तुतो न धावति। अन्यः अत्र पश्यति, कश्चन बालः धावति, वस्तुतो धावति, बालः धावति इति वदति। अत्र कल्पनाधावनं, तत्रापि तत्र व्यवहारदृष्ट्या वस्तुतो धावनं। तर्हि बालः धावति इति वाक्यस्य अत्रापि युज्यते तत्रापि युज्यते। कल्पनामात्रेपि बालः धावति, व्यवहारदृष्ट्या धावति, तत्रापि बालः धावति। इदानीं प्रश्नः, भाष्यं पठामि। भूततः परमार्थतः सृज्यमाने वस्तुनि अक्षराणां पदानाम् अनुलोम्यं नाम पदानां यथा अनुलोम विरोधो न भवति तथा अनुलोम्यो भावः आनुलोम्यम्, अनुलोम प्रतिलोम इति। आनुकूल्यम् आनुलोम्यं, प्रतिकूलं प्रातिलोम्यम्। आनुलोम्य विरोधपरिहारः, आनुलोम्यस्य विरोधो भवति, आशङ्का आगता, तत्परिहारार्थम् आक्षेपपरिहारः। अयं श्लोकः एव अस्माभिः सम्यक् चिन्तनीयः। तत्र भाष्यं किञ्चिदस्ति, अनन्तरं कथयामि। समन्वयः आनुगुण्यम् इत्यर्थः, आनुगुण्यम् अनुगुणस्य भावः। भूततः परमार्थतः सृज्यमाने वस्तुनि अभूततो मायया मायाविना एव सृज्यमाने वस्तुनि समातुल्या सृष्टिश्रुतिः। सृष्टिश्रुतिः वाक्यमित्यर्थः। इदानीं मायावी गजं सृजति, स धावति, एते पश्यन्ति जनाः। मायावी एक एव जानाति गजः नास्ति इति, इतरे गजागत गजागत इति पश्चात् धावन्ति। भवता माया दृष्टा वा? नैव, एकदा द्रष्टव्या जीवने। एतत् भो मैजिक् दृष्टा वा? अवश्यं द्रष्टव्यं तत्। अस्माकं स कथं करोति इत्येव न शक्यते। पुरुषम् एवं छिदति, अर्धमत्र अस्माकं जीवने मनसि शिरः छिन्नः, पादौ छिन्नौ, मम किमपि न भवति, एव वर्तते। एवं मायाविना सृज्यमानेपि वाक्यं तथैव, वस्तुतः छिद्यमानेपि वाक्यं तथैव। इदानीं प्रश्नः, भूततः परमार्थतः सृज्यते वस्तुनि अभूततो मायया मायाविना इव सृज्यमाने वस्तुनि समातुल्यः सृष्टिश्रुतिः नाम सृष्टिवाक्यम्। उत्पद्यते जायते इति वाक्यं वस्तुतो जायमानेपि मायाजानेपि समानम्। ननु गौणमुख्ययोः मुख्ये शब्दार्थप्रतिपत्तिः युक्ता। सत्यं गौणार्थमुख्यार्थे प्रथमतः कुत्र स्वीकार्यं? मुख्यार्थतया किल? इदानीं बालः आगच्छति इत्युक्ते स बुद्ध्या बालः वृद्धः, स बालः आगच्छति इत्यर्थो वा? बालः आगच्छति इति बाल एव आगच्छति इत्यर्थो वा? बाल एव आगच्छति इति प्रधानम्। अनन्तरं दृष्ट्वा ओ अत्र बालशब्दः प्रयुक्तः, स वृद्धोपि बुद्ध्या बालः नाम बुद्धिर्न वर्धिता, तस्मिन् बालशब्दः प्रयुक्तः इति गौणार्थः। कदा गौणार्थः? मुख्यार्थबाधः तद्योगः, तत्र अस्ति लक्षणार्थे अस्ति किल, मुख्यार्थबाधः मुख्यार्थस्य बाधश्चेत् गौणार्थो वा लक्षणार्थो वा स्वीकार्यः। मुख्यार्थेव स्वीक्रियते। प्रथमतः मुख्यार्थस्य प्राधान्यं। गौणमुख्ययोः मुख्ये सम्प्रत्ययः इति एकं न्यायः। मुख्ये सम्प्रत्ययो नाम मुख्ये प्राधान्यम् इति। गौण इदानीम् अग्निः दहति,
माणः अग्निः अधीते अनुवाकम् अग्निः दहति इत्यत्र अग्निरेव अग्निः अनुवाकम् अधीते इति अग्निशब्दस्य माणवकः इत्यर्थः तेजोवान् अनुवाकम् अधीते पदेन मुख्योऽग्निः न भवति इति कृत्वा गौणत्वं मुख्यार्थभागः कथम् अनुवाकम् अधीते अनुवाकं नाम वेदः वेदमधीते अग्निः वेदमधीते वा न माणवकः ब्रह्मचारी अधीते माणवकः शब्दः अत्र प्रसिद्धो वा सः अग्निशब्देन गौणार्थेन प्रयुज्यते एवं गौणार्थं कर्तुं मुख्यार्थस्य बाधः कश्चन भवेत् अधीते अनुवाकमिति पदद्वयं मुख्यार्थबाधे हेतुः अत्रापि मुख्ये सम्प्रत्ययः कर्तव्यः कुतः गौणार्थः क्रियते जायते आत्मनः आकाशो जायते इत्येव अर्थः किल कुतः जायते नाम जायतैव कल्प्यते एषः अर्थः कुतः क्रियते इति स्पष्टं समीचीनम् एते इति न वाद्वादि पृच्छन्ति परमात्मा सत्यः सत्येन परमात्मेन सृष्टं जगत् सत्यमेव भवति कथं भवति असत्यं सत्यः परमात्मा अनृतं सृजति वा वञ्चनां करोति वा स मायावी वा माया जायते इति वदन्ति एते एव मायावादिनः एते मायाविनः इति अस्मान् निन्दन्ति ते न जानन्ति किन्तु आक्रोशन्ति तेषां वाक्यं वयं शृणुमः चेत् सत्यः परमात्मा सत्येन परमात्मना सृष्टमिदं जगत् सत्यमेव भवेत् अनृतं नैव अनृतवादी न कथायाम् उच्यते तथा अस्मान् कथञ्चित् भावनासु प्रेरयित्वा विवेकं नाशयन्ति विवेको भवेत् भावना इति अधिकम् आगच्छति ओ सत्यं भो परमात्मा अस्माकं एवं न करोति इति भावनामाश्रित्य वदति वञ्चयन्ति इदानीं भाष्यकारः कथयति इतः परमेव अस्माकं चिन्तनं बहु मुख्यं न अग्रिमवाक्यं पश्यतु अन्यथा सृष्टेः अप्रसिद्धत्वात् गौणसृष्टिं विहाय कुत्रापि मुख्यासृष्टिः प्रपञ्चे नास्त्येव कोऽर्थः इत्युक्ते यत्र यत्र जायते इत्युच्यते सर्वत्रापि कल्पनया एव जायते मुख्यतः कुत्रापि ईषदपि न जायते एतज्जातमिति उच्यते किल कल्पनामात्रम् एतज्जातं कल्पनामात्रम् अस्मिन् प्रपञ्चे भागशो वा अखण्डशो वा यत्र यत्र जायते इत्युच्यते सर्वत्रापि दृष्टिमात्रेण जायते वस्तुतो न जायते अतः कुत्रापि मुख्यार्थः जायते इति नास्ति विद्या जायते स एव मुख्यः मत्वाक्यमेव अविद्याशब्देन योजितम् अविद्या नाम कल्पना इत्यर्थः अविद्यादृष्ट्या जायते तत्रैव अर्थः अन्या मुख्या लोके जायते इति वदन्ति वस्तुतो किमपि कुत्रापि न जायते यथा अहं वदामि जलं निष्पन्नं सत्यं वा अनिलद्वयेन निष्पन्नं नाम नूतनं वस्तु उत्पन्नं वा न तदेव रासायनिकक्रियया अन्यथा जलरूपेण अवभासते तदेव निष्पन्नमिति वक्तव्यम् अन्यथा किं भवति पुनः वस्तुद्वयं न भवति इदं यथा कथञ्चित् पुनः विज्ञानप्रक्रिया क्रियते जलं किं भवति वस्तुद्वयं भवति आम्लजनकं जलजनकमिति परमानन्दभारती पृष्टवन्तः पश्यतु आम्लजनकं दहनस्य उपकारी जलजनकं स्वयं दहति जलजनकस्य स्वभावः हाइड्रोजन् इति वदन्ति वा ऑक्सीजन हाइड्रोजन् स्वयं दहति ऑक्सीजन दहनस्य उपकारे तदुभय मिश्रितमिदं तदेव इदं किं करोति दहनं शामयति इतोपि माया किमस्ति तद्दहति एतद्दहनोपकारे एतद्दहनं शमयति अग्रिमेव शमयति कथम् एतत्तु माया न शक्यते निश्चेतुं तेषां वाक्यं सम्यक् उक्तं समीचीनं किल एकं स्वयं दहति अन्यत् दहनक्रियायाः उपकारे अस्ति तद्वयं मिश्रितमिदं जलं तदेव वस्तुद्वयं किं करोति ज्वलन्तमग्निं शमयति इदं विचित्रम् अस्ति नहि दृष्टे अनुभवः तदेकमेव एवं
अविद्या अत्र अस्ति किल भवदेव वाक्यमस्ति वा अविद्या सृष्टिविषयैव सर्वा गौणी मुख्या च सृष्टिः भवता मुख्या सृष्टिरित्युच्यते गौणी सृष्टिरुच्यते सर्वत्रापि अविद्या नाम अध्यासकल्पिता एव अस्माकं दृष्टावेव सृष्टिः वस्तुतो वस्तुनि किमपि न भवति सबाह्याभ्यन्तरो ह्यजः बाह्याभ्यन्तरेण सह सबाह्याभ्यन्तरः केचन पठन्ति सः बाह्याभ्यन्तरः हि अजः तथा न बाह्याभ्यन्तरेण सह वर्तते इति सबाह्याभ्यन्तरः इति एकं पदं सबाह्याभ्यन्तरं यः ब्रह्म अजः सबाह्याभ्यन्तरः परमात्मा अजः कुत्र बाह्यमेव अन्तः वा ईषदपि न जायते अतः एतया श्रुत्या कुत्रापि जन्म नास्ति वस्तुतः इति जन्मनिषेधः कृतः इति श्रुतेः तस्मात् श्रुत्या निश्चितं यत् एकमेवाद्वितीयम् अजम् अमृतमिति युक्तियुक्तं च युक्त्या च सम्पन्नं तदेव इति अवोचाम पूर्वैः ग्रन्थैः अतः अस्मिन् प्रपञ्चे कुत्रापि वस्तुतो नास्ति सृष्टिः सर्वत्र सृष्टिः गौणी एव गौणी नाम कल्पनामात्रा अविद्या दृष्ट्या एतत् आश्रित्य अस्माकं किं भवति कल्पना सृष्टिरित्येते वस्तु तथैव वर्तते अस्माकं कल्पनासु तद् भिन्नं भिन्नम् अभवत् इति तथा किल तथापि अस्माकं मनसि नैव विषयव्यवहारे एतदेवं भवति कदाचित् किं भवति मूलवस्तुनः उत्पन्नं वस्तु बहु विप्रकृष्टं भवति अहम् उदाहरिष्यामि काचः अस्ति किल तस्य मूलं वस्तु किं सिलिकान् सिलिकान् वस्तुनः काचस्य कार्यस्य च वैलक्षण्यं कियत् यदि कल्पना इति उच्येत तत्र काचः सिलिकान् वर्तते काचमिति पश्यति इति वक्तव्यं कथं वक्तव्यं वस्तुतो तत् किं सिलिकान् किं कथमिव दृश्यते अस्माकं दृष्ट्या कल्पनया काचः ग्लास् एवं भवति वा इति प्रश्नः अस्तु भाष्यकारः कथयति अस्माकं सामान्यबुद्धेः इदं वैषम्यम् अस्ति किल मूलवस्तुनो यत् भिन्नं तत् सामान्यबुद्धेः अवगन्तुं न शक्यते कथम् आकाशात् वायुः आकाशरूपापन्नं ब्रह्म वायुरूपेण अवभासते न तु ब्रह्म वायुरूपम् आपन्नं न भवति एवम् उच्यमाने अस्माकं कथम् इति अत एव भाष्यकारः किं करोति बहिर्मा पश्यतु अन्तः पश्यतु चैतन्यं चैतन्यमेव अवभासते सर्वदा इति अनुभवेन गम्यते तत्र कुतः एवम् अवभासते इति न प्रष्टव्यं कुतः स्वप्नो भवति इति कुतः केनचित् पृच्छ्यते वा स्वप्नो यथा भवति तथा भवति कुतः स्वप्नो भवति कदाचित् उत्तरं भवति ह्यः रात्रौ बहुधा चिन्तितम् अत एव स्वप्नः आगतः इति चिन्त्यमानेपि स्वप्नः आगच्छति पूर्वदृष्टमेव पश्यति इत्यपि न स्वप्नः एवमेव भवेत् इति जागृतिनिश्चयं कृत्वा शक्यते वा ततो केचन वदन्ति अहं जागृति बहुधा चिन्तितवान् गणितविषये उत्तरं न लब्धं रात्रौ सुप्तवान् स्वप्ने उत्तरं लब्धं तद् उत्थाय लिखितवान् कुतः स्वप्ने तद् उत्तरं लब्धं जागृति चिन्तितवान् किल अत एव स्वप्ने आगतमिति कार्यकारणभावं कल्पयन्ति वस्तुतो कार्यकारणभावः नास्ति स्वप्नः स्वप्ने एव जागृतेव तयोः कश्चन सम्बन्धः किन्तु एवं भवति इति अस्माकं मनसि अस्ति अस्माकं शिक्षणापि वदन्ति ते बहवः समस्याः ये भवन्ति चेत् निरन्तरं तदेव चिन्तयन्ति अस्य उत्तरं किमिति रात्रौ सुप्तस्य कदाचित् स्वप्ने उत्तरं लभ्यते अनुक्षणम् उत्थाय लिखन्ति बहूनां तथा अनुभवो वर्तते एतावन् मात्रेण स्वप्नस्य जाग्रतः सम्बन्धो वर्तते इति शक्यते निश्चयेन अत्र किमुच्यते स्वप्ने यः अवभासः तत् अस्माकं कंट्रोल् नास्ति जागृतिः तदेव एवं जागृत् न भवितव्यमासीत् वा यदि चिन्त्यते किं कर्तुं शक्यते वा मम अद्य रात्रौ सुप्तस्य बाल्ये उत्थानकाले बालः भवेत् पुनः वृद्धः नैव तथा चेत् सम्यक् इति अहं चिन्तयामि भवति वा जागृद्विषयपरिणामे वा आभासे वा स्वप्नाभासे वा कस्यापि जीवस्य नियमो नास्ति कंट्रोल् नास्ति तत् यथा परिवर्तनम् अतएव निश्चिन्ततया अस्माभिः किं कर्तव्यम् इदम् अयम् नामरूपात्मकः अवभासः चैतन्यमेवेति ज्ञातुं वयं समर्थाः कथं चैतन्यमेव अवभासते इति नियन्तुम् अस्माकं नियमो नास्ति
तावदेव अदेव वेदेषु इदं सर्वं यदयमात्मा इत्येव उक्तम् आत्मनः इदं कथम् उद्भूतम् इति प्रतिपादयितुं न प्रवृत्तम् वस्तुविवेकेन अस्माकं ज्ञातुं शक्यते न तु आत्मा एवम् एवम् अभवत् इति यथा विज्ञाने संवादीकरणं किं वदन्ति परीक्षणनिरीक्षणसंवादीकरणमिति तेषां क्रमः एक्स्पेरिमेण्टेशन् किं वदन्ति अब्सर्वेशन् experimentation inference. अదే परीक्षण निरीक्षण संवादीकरणमिति श्रीचरणे उच्यमानमासीत् समीचीनं किल तथा एवं चैतन्यं निधाय तत् कथम् एवं परिवर्तते इति परीक्षणं प्रयोगशालायां कर्तुं न शक्यते कस्यापि हस्ते नास्ति अतएव स्वतन्त्रः ईश्वरः इति वयं वदामः कथं सृजति कथं स्वयं स्वात्मानम् उपनिषत्सु एकं वाक्यमस्ति सो कामयत बहुस्याम् आं पृच्छामि एकः वर्तते अहं बहु स्याम् कथं भो एकः बहु स्याम् इति चिन्तयति तावदेव न सतमो तत्त्वा इदगु सर्वम् असृजत स्वयमेव तस्मात् तत् सुकृतं स्वयमेव एवम् अभवत् तस्मात् तत् सुकृतं स्वयं कृतं सुकृतं भगवान् स्वयं स्वात्मानमेव एवं कृतवान् भगवान् वा जीवो वा जीवैव भगवान् स्वयं स्वात्मानं दर्शितवान् इत्युक्ते स्वयमेव अनेकत्वम् आपन्नः वैचित्र्यमपि आपन्नः इदं कथं भवति इति पृच्छ्यते नै दृष्टेन उपपन्नं न शक्यते उत्तरम् अत एव एतावत् अस्माभिः शक्यं कर्तुं किम् एतत् सर्वं परमात्मैव इति ज्ञातुं शक्यते परमात्मा नाम चैतन्यमेव इति न तु इदं चैतन्यम् एवं कथम् अभवत् इति केनापि एक्स्पेरिमेण्टेशन् कर्तुं नैव शक्यते न बुद्ध्या ऊहितुमपि न शक्यते अहं निद्रा कथम् आगच्छति इति पश्यामि चेत् यदि रात्रौ कश्चन उपविष्टः इति चिन्त्यताम् निद्रा अद्य रात्रौ अहं सङ्कल्प्य निद्रा कथं कुतः आगच्छति चिन्तयति शक्यते वा सर्वां चिन्तां परित्यज्य उपविशति निद्रा स्वयं भवति यदि उपविशति किं भवति निद्रा एव न भवति अथवा एवं चिन्तयति अत्र रात्रौ निद्रां प्रविशामि प्रातः पुनः उत्तिष्ठामि वा न वा मरणं भवेत् वा इति चिन्तयति चेत् रात्रिस्वापकाले किं करोति निद्रा भयं निद्रा भवति चेत् तथैव मरणं भवति चेत् प्रातः उत्थानं मम इदानीं निद्रया उत्तिष्ठति किल निद्रायां प्रयत्नं कृत्वा उत्तिष्ठति वा उत्थाय निद्रायां प्रयत्नं कृत्वा निद्रया उत्तिष्ठति वा कुत्र प्रयत्नः उत्थातुं निद्रया प्रातःकाले जागृतं भवति प्रयत्नः कुत्र भवति निद्रायां प्रयत्नः भवति वा न निद्रायां प्रयत्नो न भवति उत्थानम् अभवत् किल अनन्तरं कुतः प्रयत्नः अन्योपि एवं प्रश्नः अस्ति इदानीं कश्चन आह्वयति शब्दापयति निद्रायां हे विश्वनाथ अत्र विश्वनाथः नास्ति किल तत्र गतवान् पठन् द्रष्टुं हे विश्वनाथ प्रत्यहम् उत्थापयामि अहं स नैव उत्तिष्ठति सः शब्दं श्रुत्वा उत्तिष्ठति वा उत्थाय शब्दं शृणोति वा तर्हि शब्देन उत्थितः शब्दनिमित्तम् उत्थितः कथं भवति सुषुप्तौ श्रोत्रेन्द्रियं वर्तते चेत् तर्हि किं भवेत् सुषुप्तौ जागृतः अस्ति इति भवेत् अतः सुषुप्तौ न शृणोति उत्थानानन्तरं शृणोति चेत् उत्थानाय कुतः शब्दं प्रयुक्ते उत्थितं किल शब्दः कृतः तदनन्तरं तस्य उत्थानं च दृष्टं तस्मात् कश्चन निमित्तनैमित्तिकभावः तत्र कल्पनीयः यथा दृष्टं तथा कल्पनीयमिति नो चेत् कथं सर्वत्रापि तथैव उत्थानं भवति नोत्तिष्ठति वा कदापि कदाचित् केषाञ्चित् शब्देनापि न उत्थापयितुं शक्यते एवम् आपिश्य उत्थितवान् इति कुतः बृहन् पाण्डरवासः सोमराजन् उत्तिष्ठ इति आह्वयति अजातशत्रुः नोत्थितवान् अनन्तरम् आपिश्य द्वारपालकः उत्तिष्ठ इति उत्थापितवान् तदनन्तरं प्रश्नः कैशतः अभवत् उत एतदागादिति प्रश्नः कृतः अस्माकं स्वानुभवो वर्तते स्वानुभवस्य विचारः करणीयः निद्रा अन्यस्य अनुभवः न शब्दं श्रुत्वा उत्थितवान् वा उत्थाय शब्दं श्रुतवान् वा इति अस्माकम् अनुभवेव परीक्षणीयः
किन्तु अन्यस्य न सः उत्थितवान् स श्रुत्वा उत्थितवान् वा उत्थाय श्रुतवान् वा इति तं नैव पृच्छेत् वयं निद्रया उत्तिष्ठामः शब्दं श्रुत्वा इति चिन्त्यताम् शब्देन उत्थानम् अभूत् वा उत्थाय अनन्तरं शब्दान् श्रुतवान् वा इति भवद्भिरेव चिन्त्यताम् अहम् एकं वदामि वार्ताकाराः किं कुर्वन्ति इदम् उदाहरणं श्रुतिः अज्ञानात् उत्थापयति किल चैतन्यं सूचयति शब्दशक्तेरचिन्त्यत्वात् ते वदन्ति सुषुप्तिकमपि शब्दः प्रविशति अतः ब्रह्मात्मतत्त्वं तद् बोधयति इति अङ्गीक्रियताम् इति उच्यते दृष्टान्तत्वेन इदं किं मया यदुक्तं शब्दं श्रुत्वा उत्तिष्ठति इति वयम् अङ्गीकुर्मः किल तत्र शब्दशक्तेः सामर्थ्यमस्ति चैतन्यमपि तत् प्रविशति अन्यत् किमपि न प्रविशति अतः श्रुतेः तादृशं सामर्थ्यमस्ति इति श्रद्धया विश्वस्यताम् इति दृष्टान्तत्वेन उदाहरणं सम्यक् अस्ति एवं एकमेवाद्वितीयम् अजम् अमृतं युक्तियुक्तं च युक्त्या च सम्पन्नं तदेवेति अवोचाम पूर्वैः ग्रन्थैः तदेव श्रुत्यर्थो भवति नेतरत् कदाचिदपि इदानीम् एकमेव वस्तु मध्ये मध्ये उत्पन्नमिति उच्येत तर्हि अस्माकं कल्पनामात्रं इदानीं वस्त्रम् उत्पन्नं कार्पासे वस्त्रकल्पना जाता इति वस्तुतो कार्पासे एव वस्त्रं नोत्पन्नं किन्तु कदाचित् किं भवति दूरेण बहु विकारेण भवति चेत् किमपि उत्पन्नमेव भाति इदानीं बीजं वृक्षो भवति इति चिन्त्यताम् बीजम् एतावत् प्रमाणं वृक्षः महाप्रमाणः तर्हि बीजात् वृक्षः उत्पन्नो वा बीजान्न बीजेन उपचितावयवेन उपचिताः अवयवाः किः मृदा वारिणा तेजसा च अवयवाः वर्धिताः अन्तः बीजे वृक्षस्य चित्रमासीत् क्रमेण वर्धितम् एवम् उत्पन्नम् इति वदामः इदानीमपि वयं वदामः यावत् तेजः प्रविष्टं यावत् जलं प्रविष्टं यावत् पृथिवी प्रविष्टा तथैव वर्तते वा न वा वृक्षस्वरूपे विद्यमाने इदं वृक्षं पश्यति वृक्षः पृथिव्याः अन्यः इति वदति वृक्षे पृथिव्यंशः यावत् वर्तते जलांशो यावत् वर्तते तैजसांशो यावत् वर्तते तथैव वर्तते किल किम् उत्पन्नं तथैव पृथिवी भवति चेत् पृथिवी उत्पन्ना उच्यते वा नैव एवं तावदस्माभिः विवेकः करणीयः सर्वदा स्वरूपं चैतन्यं तथैव वर्तते अन्यथा आभाति तत्रैव अस्माकं सर्वत्र गौणी सृष्टिः अतएव वदति न कश्चित् जायते जीवः संभवोऽस्य न विद्यते एतत्तदुत्तमं सत्यं यत्र किञ्चिन्न जायते अस्मिन् प्रपञ्चे कुत्रापि क्वचिदपि ईषदपि कदापि न जायते एवम् अस्माकं सिद्धान्तः तदानीं किं भवति मनः शान्तं स्वस्थं सुनिर्वाणम् अकथ्यं सुखमुत्तमम् तथा निस्तिष्ठति ओ तत्र तथा किमपि न भवति ब्रह्म ब्रह्मैव भवति अन्यत् किमपि नास्ति उषयो तत्र एवम् अभवत् कुत्रापि न भवति मम एतद्वाक्यं श्रुत्वा यस्य नाहङ्कृतो भावः बुद्धिर्यस्य उत्तरार्थः हत्वापि स इमान् लोकान् मम किमुक्तवान् भगवान् हत्वापि इमान् लोकान् एकं व्यक्तिना इमान् लोकान् तत्रापि बहुजन इमं लोकमिति न इमान् लोकान् हत्वापि नहन्ति न निबध्यते श्रुतावपि वर्तते इन्द्रः कथयति त्रिशीर्षाणं त्वाष्ट्रम् अहनम् अरुन्मुखान् यतीन् सालाविकेभ्यः प्रायच्छं लोम च न नीयते तस्य मय इति उक्तवान् तत् आत्मज्ञानं तादृशम् ईषदपि कर्म न भवति ईषदपि विक्रिया न भवति ईषदपि कुतूहलं नास्ति ब्रह्मैव सर्वदा वर्तते एवमेव सिद्धान्तः समयः समाप्तः यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या
स्वरूपान्तां शारदां प्रणमाम्यहम् शारदां प्रणमाम्यहम्